गणानान्त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्त्रपुस्तमं ज्येष्ठराजं ब्रह्मणस्पत आनस्तृणवन्नोतिभिः सीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्रिजवतु श्रीमहासरस्वत्यै नमः। हरिः ओम्। अर्चत प्रार्चत प्रियमेधासोऽर्चत अर्चन्तु पुत्रकावतपुरन्नरुष्णुवर्चत अर्चत प्रार्चत। ॐ तेऽप्यश्वजातवेदो भग्नं निरुद्धं मम शोकुश्च मह्यवावः जीवनं च दिशो दिशा जीवं मृत्वाल्या। ओम मम अग्ने वर्चाविहवे स्वस्तु वयन्त्वेन्धानास्तनुपं दुषेम मह्यन्नमन्तां प्रतिहस्तसहस्रस्त्वयाध्यक्षेण पृतनाजयेम। मम देवाविहवे हन्तु सर्व इन्द्रावन्तो मरुतो विष्णुरग्निः मम अन्तरिक्षमरुगोपमस्तु मह्यं वातः पवतां कामे अस्मिन् मयि देवाद्रविणमायजन्तां मय्यासीरस्तु मयि देवहूतिः देव्या होतारावणिषन्तपूर्वेरिष्टाः स्याम तनुवासुवीराः मह्यं यजन्तु मयानि हव्याकोतिः सत्या मनसो मे अस्तु येनो मानिकां गतमच्छनाहं विश्वे देवासो अधिवोचता मे देवीश्चरर्वेरुणः कृणोत विश्वे देवास वीरयध्वं मास्महि प्रजयामादनोभिर्मारधामद्विषते सोमराजन् अग्निरमन्यं मृदुनुदन् वरस्तात् दग्धो गोपाः परिवाहिनस्त्वं प्रत्यञ्चोयन्तनुगतः पुनस्ते महिषां चित्तं प्रबुधा विनेशतो धाता धातॄणां धुवनस्य यस्पतिर्देवकं सवितार बभिमातिशाहम् इमं यज्ञमस्विनो भा बृहस्पतिर्देवाः पान्तु यजमानन्यर्थात् पुरुव्यचानो महेशस्तर्मेकं सदस्मिन् हवे पुरुहोतः पुरुक्षो सनः प्रजाये हरियस्त्वमणिजेन्द्रमानो रेरुषोमापराधाः येन स्तवत्नापते भवन्तीन्द्राग्निभ्यामवबाधामहेतान् वसवो रुद्रादित्या उपरिस्पृशन्नोग्रं जेत्थार अधिराजमक्रन् रवाञ्चमिन्द्रममुतो हवामहे योगो युब्धनयितस्व चिद्याः मन्नो यज्ञं हवेजतस्वास्य कुर्मो हरिवो मेदिनन्द्वा याः फलिनेर्या अफला पुष्पायाश्च पुष्पिनेः बृहस्पतिप्रसूतास्तानो मुञ्चन्तकुंहसः ॐ देवीं वाचमजनयन्त देवास्तां विश्वरूपाः प्रसवो वदन्ते सा नो मन्द्रेशमोर्जन्दुहानाधेनुर्वा यस्मानुपसुष्टुतैतो अयं मुहूर्तस्तु मुहूर्तोऽस्तु यस्य वो नामरूपाभ्यां या देवी सर्वमङ्गला रजोस्तमुस्मरणात् पुंसां सर्वतो जयमङ्गलं शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपदे देङ्घ्रिमो स्मरामि यत्र योगेश्वरः कृष्णो यत्र वार्धो धनुर्धरः तत्र श्रीरुजोर्भोजद्रवाणीतिर्मतिर्मम हृदे सकलकल्याणाभाजनं यत्र जायते पुरुषस्तमयं नित्यं व्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलं येषां हृदिस्थो भगवान् मङ्गलायतनं हरेः लाभस्तेषां दियस्तेषां गतस्तेषां पराभवः येषामिन्दीवरस्यामो हृदयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भुजो भुजो नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते श्रीलक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः विजयपुरन्दराभ्यां नमः वरुन्धदेवशिष्टाभ्यां नमः श्रीसीतारामाभ्यां नमः सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो नमो नमः चेकर्पुनाशमणि आचम्य प्राणानाचम्य आचम्यापं केशवाय स्वाहा ओं नारायणाय स्वाहा ओं माधवाय स्वाहा ओं गोविंदाय नमः ओं विष्णवे नमः ओं मधुसूदनाय नमः ओं त्रिविक्रमाय नमः ओं वामनाय नमः ओं श्रीधराय नमः ओं ऋषिकेशाय नमः ओं पद्मनाभाय नमः ओं दामोदराय नमः ओं शङ्करशनाय नमः ओं वासुदेवाय नमः ओं प्रद्युम्नाय नमः ओं अनिरुद्धाय नमः ओं वृषोत्तमाय नमः ओं मधोक्षजाय नमः ओं नारसिंहाय नमः ओं अच्युताय नमः ओं जनार्दनाय नमः ओं उपेन्द्राय नमः ओं हरये नमः ओं श्रीकृष्णाय नमः ओं श्रीकृष्णवरब्रह्मणे नमः उत्तिष्ठन्तु भूतपिशाचाः
एते भूमिभारकाः एतेषां विरोधेन ब्रह्मकर्मसमारभे ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यं ॐ तस्थवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मम भोज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्सुवरों यजमानस्य उपात्ता मम अनुकोंడి कृतक्षय द्वारा श्री परमेश्वर उद्दिश्य श्री परमेश्वर प्रीत्यर्थं शुभार्थं च शुभे शोभने मंगले मुहूर्ते अत्र पृथिव्यां जम्बोद्वीपे वरदवर्षे वरदखण्डे मेरोहर्दक्षिणदिग्भागे श्रीशैलस्य वायुव्यप्रदेशे कृष्णावेण्यां गोदावर्योर्मध्यदेशे यजमानस्य लक्ष्मीनिवासगृहे स्वगृहे समस्तदेवता ब्राह्मणहरिहरसन्निधौ अस्मिन् वर्तमान व्यवहारिकचान्द्रमानेन श्रीपराभवनसंवत्सरे उत्तरायणे वसन्तऋतौ वैशाखमासे कृष्णपक्षे नवम्यां वासरस्तु हिन्दुवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरण एवं गुणविशेषण विशिष्टायां शुभतिथौ श्रीपरमेश्वर उद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं श्रीमान् श्रीमतः श्रीवस्थितगोत्रः वेङ्कटसत्यशिवरां नामधेयस्य श्रीवस्थितगोत्रोद्भवस्य वेङ्कटसत्यशिवरां नामधेयस्य यजमानस्य द्रौपत्न्याः विमला नामदेवत्याः यजमानस्य कुमारस्य नागशुद्धचैतन्य नामधेयस्य द्रौपत्न्याः सुमा नामदेवत्याः यजमानस्य सह कुटुम्बानां श्रीमान् श्रीमतः कृष्णमाधव शर्मा सान्निध्यगोत्रः फणिकृष्णमाधव शर्मा फणिकृष्णमाधवशर्मा नामधेयस्य धर्मत्न्याः गौरीपूर्णशरण्य नामदेवत्याः यजमानस्य सह कुटुम्बानां हरिहरगोत्रोद्भवस्य स्वामी शुद्धानंद सरस्वती नामधेयस्य यजमानस्य सह कुटुम्बानां చెప్పండి मम अस्माकं सहकुटुम्बानां क्षेम स्थैर्य धैर्य विजय अभय आयुः आरोग्य ऐश्वर्य वृद्ध्यर्थं धर्मार्थ काममोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं मम इष्टकाम्यार्थ फल सिद्ध्यर्थं मम संपूर्ण आयुरारोग्यता सिद्धिद्वारा आयुर्वर्चः यशः बलादि वृद्ध्यर्थं मम सकलकार्य दिग्विजय सिद्ध्यर्थं मम सर्वबाधा निवृत्त्यर्थं सर्वदोष परिहारार्थं मम जन्मराशि वशातु नामराशि वशातु जन्मांश वशातु नामांश वशातु जन्मनक्षत्र वशातु नामनक्षत्र वशातु जन्मलग्न वशातु नामलग्न वशातु देवे ग्रहाः अरिष्ट स्थानेषु स्थिताः अत्यंत शुभ एकादशस्थान फल अवाप्त्यर्थं मम कुमारस्य सत्सन्तान सौभाग्य फल प्राप्त्यर्थं पुत्र पौत्राभिवृद्ध्यर्थं मम कुमार्याः सत्सन्तान सौभाग्य फल अवाप्त्यर्थं पुत्र पौत्राभिवृद्ध्यर्थं मम हरिहर गोत्रोद्भवस्य स्वामी शुद्धानंद सरस्वती स्वामिनः संपूर्ण आयुरारोग्यता सिद्ध्यर्थं अन्योन्य सहायेन महन्यास पूर्वक रुद्र वाराभि सेचनं च करिष्ये भवानी शंकर स्वामी देवता प्रीत्यर्थं अन्योन्य सहायेन महन्यास पूर्वक रुद्र वाराभि सेचन आख्यं करिष्यमानः आदौ निर्विघ्नेन परिशम अवाप्त्यर्थं श्री महागणाधिपति पूजनं च करिष्ये तदंग कलशाराधनं च करिष्ये कलशाराधनं च करिष्ये कलशं गन्धपुष्पाक्षतैरभ्यर्च कलश
वरहस्य मुखे विष्णुः कण्ठे रुद्रस्तमाश्रितः मूले तत्र सुतो ब्रह्मा मध्ये मातृगुणाः स्मृताः क्षोदसागरास्तर्वे सप्तद्वीपावसुन्धरा अर्घ्वेदोदे दुर्वेदः सामवेदोऽह्युदर्वणः अङ्गैश्चदहितास्तर्वे कलशाम्बुधमाश्रिताः ममाकलहे सदावद् पवित्रे प्रतिष्ठ्यते उक्तैर्यज्ञेषु वर्तते आपो वा इदं सर्वं विश्वाभूतान्यापः प्राणाव आपः पशव आपोन्नमापोऽमृतमापः सम्राडाप विराडापस्तुराडापश्चन्दागुस्यापो ज्योतिगुस्यापो योगुस्यापः देवता आपो भूर्भुवस्तु वरापवो गङ्गे चमने कृष्णे गोदावरदरस्वते नर्मदे हन्ति कावेर्यौ जलेऽस्मिन् सन्निधिं कुरु आयान्त्रिकलशपूजार्थं दुरदक्षयकारकाः कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष्य देवं सम्प्रोक्ष्य आत्मानं च सम्प्रोक्ष्य ओं गणानां त्वा गणपतिं हवामहे कविं कवीनां मुहमस्त्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनस्तनवन्नोतभिस्तेदहादनं श्रीमहागणाधिपतिं साङ्गं सायुधं सवाहनशक्तिपत्नी पुत्रपरिवारसमेतम् अस्मिन् हरिद्राबिम्बे श्रीमहागणाधिपतिमावाहयामि स्थापयामि पूजयामि ओं वसुनेते पुनरस्मासु चक्षुपुनःप्राणमिहनो देहि भोगं जोक्पश्यं सूर्यमुच्चरन्तमनुमते हृदयानस्वस्ति व्रतं वै प्राणामृतमापः प्राणानेव यथा स्थान उपक्वयते स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव ममाभिमुखो भव स्थिरासनं कुरु श्रीमन्महागणाधिपतये नमः ध्यायामि ध्यानं समर्पयामि महागणाधिपतये नमः आवाहयामि आसनं समर्पयामि महागणाधिपतये नमः आदयोः पाद्यं समर्पयामि आसनं समर्पयामि महागणाधिपतये नमः आदयोः पाद्यं समर्पयामि आदयोः पाद्यं समर्पयामि महागणाधिपतये नमः हस्तयोः अर्घ्यं समर्पयामि महागणाधिपतये नमः मुखे आचमनीयं समर्पयामि औपचारिकस्नानं ओमापोहिष्टामयो भवस्नान ऊर्जे दधातन महेरणाय चक्षसे योपस्थितमोरहस्तस्य भाजेते हनः विशतीर्वमातरः तस्मारङ्गमामभोजस्य क्षयाय जन्मधः आपोजनेतायनः महागणाधिपतये नमः शुद्धोलकस्नानं समर्पयामि भद्रं कर्णे विष्णुयामदेवाः హారతి కర్పూరం అప్పుడు చేయలేదు సరేలే అయితే దీన్ని ఉపాయం చెప్తాను హారతి ఇచ్చేది ఇక్కడే హారతి ఇచ్చేది కదా లేదుగా కాయ కొట్టే ఇక్కడ ओम याः फलिनेर्या फलापुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगं हसः ओम नमस्कारं చేసుకోండి భద్రం కర్ణే విష్ణుయామదేవాः భద్రం పశ్యేమాక్షభిర్యజత్రాः శ్రీరంగైస్తుష్ట్వాగం హస్తనోభిः యసేమ దేవహితం యదాజः స్వస్తి న ఇంద్రో వృద్ధస్రవాः స్వస్తి నః పూషా విశ్వవేదాः స్వస్తి నస్తార్క్ష్యోరిష్ఠనేమిः స్వస్తి నో బృహస్పతిర్దధాతు ఓం శాంతి శాంతి శాంతిः ఓం లం నమస్తే గణపతయే తమేవ ప్రత్యక్షం తత్వమసి తమేవ కేవలం కర్తాసి తమేవ కేవలం ధర్తాసి తమేవ కేవలం హర్తాసి తమేవ సర్వం కల్విదం బ్రహ్మాసి త్వం సాక్షాదాత్మాసి నిత్యం అర్థం వచ్మి హత్యం వచ్మి అవత్వం మాం అవక్తారం అవస్త్రోతారం అవదాతారం అవధాతారం అవానుచానమవశిష్యం అవపశ్చాత్తాతో అవపురస్తాతో అవోత్తరాత్తాతో అవదక్షిణాత్తాతో అవదోర్ధ్వాత్తాతో అవాధరాత్తాతో సర్వతో మాం దాహి బాహి సమంతాత్ త్వం వాంగ్మయస్త్వం జన్మయః త్వమానందమయస్త్వం బ్రహ్మమయః త్వం సచ్చిదానందాద్వితీయోసి త్వం ప్రత్యక్షం బ్రహ్మాసి త్వం జ్ఞానమయో విజ్ఞానమయోసి సర్వం జగదిదం తత్తో జాయతే సర్వం జగదిదం తత్తిష్టతే సర్వం జగదిదం జలయమేష్టతే సర్వం జగదిదం ప్రత్యేతే త్వం భూమిరాపో నలో నిలో నభః త్వం చత్వారివాక్పదాని త్వం గుణత్రయాతీతః త్వం దేహత్రయాతీతః త్వం కాలత్రయాతీతః त्वं मूलाधारास्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः रामयोगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्तु वरोम् अनादेन् पूर्वमुश्चार्यावर्णादेन् तदनन्तरम् अनुस्वारः वरधरः अर्धेन्दुलहितं तारेण रुद्धम् एतत्तव मनस्वरूपं लकारः पूर्वरूपम्
అకారో మధ్యమ రూపం అనస్వారశ్చాంత్య రూపం బిందురుత్తర రూపం నాథస్సంధానం సంహితా సందేహ శైషా గణేశీ విద్యా గణక ఋషి నిర్గాయత్రీ ఛందః శ్రీ మహాగణపతిర్దేవత ఓం గం గణపతయే నమః ఏకదంతాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంతి ప్రచోదయాత్ ఏకదంతం నిద్రహస్తం వాసమంకుశధారిణం రసం చ వరదం హస్తైర్విభ్రాణం శకద్వయం రక్తం లంబోదరం శూర్పశికన్నికం రక్తవాసినం రక్తగంధానులిప్తాంగం రక్తపుష్పైస్తు పూజితం భక్తానుకంపినం దేవం జగత్కారణమచ్యుతం ఆవిర్భూషం చ సృష్ట్యాదవృకృతే పురుషాత్పరం ఏవం ధ్యాయతి యోనిత్యమయోగే యోగినాం మనః నమో ప్రాతపతయే నమో గణపతయే నమః ప్రమథపతయే నమస్తేస్తు లంబోదరాయ ఏకదంతాయ విఘ్నవినాశినే సవసుతాయ శ్రీవరదమూర్తయే నమో నమః గుణమహాగణాధిపతయే నమః శుద్ధోదకస్నానం సమర్పయామి స్నానానంతరం శుద్ధ ఆచమనీయం సమర్పయామి వస్త్రం అభివస్త్రాసవసన అంద్రసా విధేన శుతగా పూజమానః అభిచంద్రావర్తవేన హిరణ్యాం దుష్టానదినో దేవసోమ మహాగణాధిపతయే నమః వస్త్రం సమర్పయామి వస్త్రార్థ్యక్షతాన్ సమర్పయామి ఓం మహాగణాధిపతయే నమః యజ్ఞోపవేతం పరమం పవిత్రం ప్రజాపతేర్యశ్చ హైతం వరస్తాతో ఆయుష్యముఖిమృతం చ శుభ్రం యజ్ఞోపవేతం పరమస్సేజః యజ్ఞోపవేతార్థ్యక్షతాన్ సమర్పయామి గంధం గంధద్వారాంధ్రాదృశామృతపుష్టాం గ్రహణీయం ఈశ్వరేగం సర్వభూతానాం तामिहो भक्वये श्रियं महागणाधिपतये नमः विगन्धां धारयामि आयनेते वरायने दुर्वारहन्तु पुष्पनेः रास्पुनरेकहमुद्रस्य गृहाय मे अलङ्करणार्थमक्षतान् समर्पयामि अक्षते पूजयामि पुष्पे पूजयामि ओम सुमुखाय नमः ओम निकदन्ताय नमः ओम कपिलाय नमः ओम गजकर्णिकाय नमः ओम लंबोदराय नमः ओम निकटाय नमः ओम विघ्नराजाय नमः ओम गणाधिपाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम दालचन्द्राय नमः ओम गजाननाय नमः ओम कर्तुण्डाय नमः ओम शूर्पकर्णाय नमः ओम हेरम्भाय नमः ओम स्कन्दपूर्वजाय नमः कुमारगुरवे नमः ओम सर्वसिद्धिप्रदायकाय नमः ओम महागणाधिपतये नमः नानाविध परिमलपत्रपुष्पाक्षतानि समर्पयामि धूपम् శాంతి తెచ్చే కూర్చో ఇప్పుడు ఏసీ వేసుకోవాలి ఏసీ లేదు ఇది పని చేయట్లేదు పాడైపోయింది ఏమో బాగు చేయడానికి చాలా అది 2 ఏళ్ళ నుంచి 3 ఏళ్ళ నుంచి బంద్లో ఉంది కదా. లేకపోతే ఇంతేనండి మనం రోజు వాడుకుంటే పద్ధతిలో ఉంటుంది. రోజు వాడకలు కూడా అతిగా వాడినా కష్టమే ఏ వస్తున్నాయి. అది బట్టతో పట్టుకుంటూ సరే మీరు చెప్పిన పని చేస్తే బట్టి లాస్ట్గా పని చేయండి. वनस्पतिर्भवेद्दिव्यैर्नानागन्धैर्संयुतः अग्रे यस्त्रवदेवानां धूपोऽयं प्रतिगृह्यतां श्रीमन्महागणाधिपतये नमः. श्रीमन्महागणाधिपतये नमः. धूपमाग्रापयामि दीपं दर्शयामि धूपदीपान्द्रहुद्धा आचमनीयं समर्पयामि. नैवेद्यं भूर्भुवस्सुवः. भूर्भुवस्सुवः. ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयाद्धत्यं दत्तेन संजातमस्तमृतमस्तनमसि ब्रह्मागणाधिपतये नमः. कदली बलहेद नारिकेलकलान्वेदयं प्राणाय स्वाहा बाणाय स्वाहा ज्ञानाय स्वदानाय स्वदानस्य मध्ये आनिमहोर्प्याम् उत्तरापोहसमर्प्य अष्टो प्रक्षालयामि पादो प्रक्षालयामि. शुद्धाचमनीयं समर्पयामि. मनोन्मनाय ताम्बूलमर्पयामि. ताम्बूलार्थम् अक्षतान् समर्पयामि.
हिरण्यगर्भगर्भस्तु महिमवेदुभावसोः सुवर्णपुष्प दक्षिणां समर्पयामि मङ्गलनीराजनं हिरण्यपात्रं मधो पूर्णं दधाति కానీ బంద్ చేస్తేనే పని అవుతుంది లేకపోతే మామూలుగా నమస్కారం చేద్దామంటే చేద్దాం హిరణ్యపాత్రం మధో పూర్ణం దధాతి మనువ్యోధానేతి ఏకదా బ్రహ్మణ ఉపహరతి ఏకదైవ యజమాన ఆయుస్తేజో దధాతి మహాగణాధిపతయే నమః कर्पूरानंदमंगल नीराजनं दर्शयामि नीराजनानंदन शुद्ध आचमनीयं समर्पयामि नमस्करोमि जय बोलो गजानन महाराजो की जय मंत्रपुष्पं ओम समुखश्चैकदन्तश्चकपिलो गजकर्णिकः लम्बोदरश्चविग्रविघ्नराजो गणाधिपः धूमकीर्तनादिक्षपालचन्द्रो गजाननः उक्रदण्डस्थूर्पकर्णहेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठे स्तुनयादपि विद्यारम्भे वाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते उन्महागणाधिपतये नमः दिव्यसुवर्णमन्त्रपुष्पं समर्पयामि आत्मप्रदक्षिण नमस्कारान् समर्पयामि चित्रमाश्चादयामि चामरं मेदयामि वाद्यं घोषयामि नृत्यं दर्शयामि अश्वानारोहयामि गजानारोहयामि समस्त शक्त्योपचार भक्त्योपचार राजोपचार पूजा समर्पयामि यस्य स्मृत्यासनामोक्त्यपूजा क्रियादिषु दूरं सम्पूर्णधान्यार्थव्यवन्देतमच्युतं मन्त्रहीनं क्रियाहीनं भक्तिहीनं गणाधिप यत्पूजमया देव परिपूर्णं तदस्तनयाध्यानावाहनादि षोडशोपचारपूजया च अवसरनैवेद्येन च भगवान् सर्वात्मकः सर्वं श्रीमहागणाधिपतिदेवता सुप्रीता प्रसन्नवरदो भूत्वा उत्तरे शुभकर्मण्यविघ्नमस्तुति भवन्तो ब्रुवन्तु उत्तरे शुभकर्मण्यविघ्नमस्तु ब्रह्मगणाधिपतिप्रसादं यजमानस्य शिरसा गृह्णामि शतमानं भवति शतायुः प्रतिष्ठतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते गणपति मुंडुकालिच्छनु కొంచెం యజ్ఞేన యజ్ఞమైదం తదేవాస్తాన్ సర్వాన్ ప్రథమాన్యాసనదేహనాకం మహిమానస్తం దేత్ర పూర్వేధాభ్యాస్తం దేవాః బ్రహ్మగణాధిపతయే నమః యథాస్థానం ప్రవేశయామి క్షేమాయ పునరాగమనాయ చ పూర్వసంకల్పిత ప్రకారేణ మహన్యాస ఆరాయణం చ కరిష్యే ओम श्री गुरुभ्यो नमः हरिः ओम अधातः पञ्चाङ्गरुद्राणाम् ओङ्कारमन्त्रसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदन्मोक्षं तस्मै ओङ्काराय नमो नमः ओं भूर्भुवस्सुवः ओं नमस्ते रुद्रमन्यभूतो देशवे नमः नमस्ते वस्तु धन्वने बाहुभ्यां हृदे नमः ओं खं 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 ओं नमो भगवते रुद्राय नमो पूर्वाङ्गरुद्राय नमः महादेवं महात्मानं महाभातकनाशनं महापापहरं वन्दे मकाराय नमो नमः ओं भूर्भुवस्सुवः ओं निधनपतये नमः निधनपतान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः सर्वाय नमः सर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतस्तोमस्य सूर्यस्य सर्वलिङ्गगुस्तापयते पाणिमन्त्रं पवित्रम् ॐ झं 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 ॐ नमो भगवते रुद्राय ॐ दक्षिणाङ्गरुद्राय नमः शिवं शान्तं निगन्नाथं लोकानुग्रहकारणं शिवमेकं ब्रह्मं दशिकाराय नमो नमः ओं भूर्भुवस्सुवः ओं शिं अपैतु मृत्युरमृतन्न आगन्वयवस्त्वतो नो भयं कृणोतु वर्णं वनस्पतेरिभाविनस्तीयतागुमरिस्थितानस्य जीवतेः ओं डन्धन् डन्धन्नं ओं नमो भगवते रुद्राय शिं ॐ पश्चिमाङ्गरुद्राय नमः वाहनं वृषभोजस्य वादके कण्ठभूषणं वामे हत्युतरम्बं देवकाराय नमो नमः ओं भूर्भुवस्सुवः ॐ वां प्राणानां ग्रन्थेरशरुद्रोमाभिशान्तकः तेनान्येनाप्याजस्व ओं दन्धन् दन्धन्नं ओं नमो भगवते रुद्राय वां ॐ उत्तराङ्गरुद्राय नमः यत्र कुत्रस्थितं देवं सर्वव्यापनमेश्वरं यल्लिङ्गं पूजये नित्यं यकाराय नमो नमः ओं भूर्भुवस्सुवः ॐ यं यो रुद्रो अग्नौ यो अप्सु यौहदीसु यो रुद्रो विश्वा भुवना विवेह तस्मै रुद्राय नमो अस्तु ओं बं भं बं भं बं ओं नमो भगवते रुद्राय यं ॐ ऊर्ध्वाङ्गरुद्राय नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् संवर्ताग्नितटिप्रदीप्तकनकप्रस्पर्धितेजोमयं गम्भीरध्वनिविस्तृतो गृदहनप्रोद्भासिताम्राधरम् अर्धेन्दुद्युतिलोलपिङ्गलजटाभारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः
ఓం అం గంఘం గంఘంగం ఓం నమో భగవతే రుద్రాయ ఓం నం పూర్వముఖాయ నమః అఘోరేభ్యో ఘోరేభ్యో ఘోరఘోరతరేభ్యః सर्वेभ्यः नमस्तेऽस्तु रुद्ररूपेभ्यः कालाभ्रभ्रमराञ्जनद्युतनिभं यावृत्तपिङ्गे क्षणं कर्णोद्वासितभोगिमस्तकमनित्रोत्किन्नदंष्ट्राङ्कुरं सर्पप्रोतकबालशक्तिसकलव्याकीर्णसञ्चारकं वन्दे दक्षिणमेश्वरस्य कुटिलभ्रूभङ्गरौद्रं मुखम् ओं इं झञ्झं यं ओं नमो भगवते रुद्राय ओं मं दक्षिणमुखाय नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्व मां भवोद्भवाय नमः प्रालेजाचलचन्द्रकुन्धधवलं गोक्षीरभेन प्रभं भस्माभ्यक्तमनङ्गदेहदहनज्वालावलीलोचनं ब्रह्मेन्द्रादिमरुद्गणैः स्तुतिपरैरभ्यर्चितं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थानोर्मुखं पश्चिमम् ॐ वुं टन्ठन् टन्ठन्नं ॐ नमो भगवते रुद्राय ॐ शिं पश्चिममुखाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः गौरं कुङ्कुमपङ्किलं शिथिलकं व्यापण्डगण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षण रसस्तमहस्तकर्णोत्पलं स्निग्धं बिम्बबलादिरप्रहरितं नीलालकालं कृतं वन्दे पूर्णशशाङ्कमन्नल्लिभं मुक्तं हरस्योत्तरम् ॐ ऐं दन्धन् दन्धन्नम् ॐ नमो भगवते रुद्राय ॐ वां उत्तरमुखाय नमः ईशानस्त्रवविद्यानामीश्वरस्त्रवभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो व्यक्ताव्यक्तगुणेतरं शिविमलं शत्रुं सतत्वात्मकं तस्मादुत्तरतत्त्वमक्षरमदेव्येजं सदा योगिभिः वन्दे तामसवर्जितं त्रैणं सूक्ष्मं परं शान्तं पञ्चममीश्वरस्थविनं कव्यापितेजोमयम् ॐ ॐ भं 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 ॐ नमो भगवते रुद्राय ॐ यम् ऊर्ध्वमुखाय नमः पूर्वे पशुपतिः पातु दक्षिणे वासुशङ्करः पश्चिमे पादविश्वेशो नीलकण्ठस्ततोत्तरे ईशान्यां पातु मां सर्वो आग्नेयां पार्वतीपतिः नैऋत्यां पातु मां रुद्रो वायव्यां नीललोहितः ऊर्ध्वेदलोचनः पातु अधराजां महेश्वरः एताभ्यो दशदिग्भ्यस्तु सर्वतः पातु शङ्करः नारुद्रो रुद्रमर्चयेत् न्यासपूर्वकं जपहोमार्चनाभिषेकविधं याख्यास्यामः याते रुद्रशिवातनोरघोरापापकाशने जयानस्तनुभाषं तमजागरिसन्तः विचाकसेः शिखायै नमः अस्मिन् महत्यर्नमे अन्तरिक्षे भवाधे तेषाकं सहस्रयोजने वधन्वान् तन्मसे शिरसे नमः सहस्राणि सहस्रशो ये रुद्रादिभूम्यां तेषाकं सहस्रयोजने वधन्वान् तन्मसे ललाटाय नमः हगुंसस्सु च शतुसुरं तरिक्षसत्तोतावेतिर्दुरोनसतो सद्वारहदोतहद्यो महदब्जा गोजा अर्धजाद्रिजार्थं बृहत् पुरोरुमुध्याय नमः त्र्यम्बकं विजामहे सुगन्धं पुष्यवर्धनं पुरवारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृतातो नेत्राभ्यां नमः नमस्तुत्याय च पथ्याय च नमः काट्याय च नीप्याय च कर्णाभ्यां नमः मानस्तोकेतनये मान आयुष्यमानो गोषुमानो अश्वेश्वरीरिषः वीरान्मानोर्द्रभावितो वधेरविस्मन्तो नमसा विधेमदे नासिकायै नमः अवदप्त्यधनुष्टकं सहस्राक्षहते सुधे निशीर्यहल्यानां मुखाशिवो नस्तुमना भव मुखाय नमः नीलग्रीवासिकण्ठाः सर्वाधः क्षमाचराः तेषाकं सहस्रयोजने वधन्वान् धर्मसे कण्ठाय नमः नीलग्रीवासिकण्ठाधिपकमुद्रापस्थिताः तेषाकं सहस्रयोजने वधन्वान् धर्मसे उपकण्ठाय नमः नमस्ते अश्वायुधायानाहता कृष्णवे उभाभ्यामुदते नमो बाहुभ्यां दवधन्वने बाहुभ्यां नमः याते हेतनमेडुष्टमहस्ते बभूवते अधुनः आत्मान् विश्वदष्टमयक्ष्मजापरिभुजा उपबाहुभ्यां नमः एतीर्धान् प्रतिलं दुश्रुकावन्तोनिसङ्गिनः तेषाकं सहस्रयोजने वधन्वान् धर्मसे हस्ताभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्व मां भवोद्भवाय नमः अङ्गुष्ठाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतमनाय नमो मनोन्मनाय नमः तर्जनेभ्यां नमः घोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः
सर्वेभ्यः नमस्तेऽस्तु रुद्ररूपेभ्यः मध्यमाभ्यां नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् अनामिकाभ्यां नमः ईशानस्त्रविद्यानामीश्वरस्त्रभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवों कनिष्ठिकाभ्यां नमः नमः क्रिकेभ्यो देवानां हृदयेभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमः पृष्ठाय नमः नमस्तक्षभ्यो दकारेभ्यश्च वो नमः कक्षाभ्यां नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्जपते नमः पार्श्वाभ्यां नमः विद्यं ननः कक्षाभ्यां नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्जपते नमः पार्श्वाभ्यां नमः विद्यं ननः कवर्जनशल्यवानवागमुताम् अनेहन्नस्ये सव आभुरश्च संगतेः जठराय नमः हिरण्यगर्भस्तमवर्तताग्रे भूतस्य जातपतिरेकासीत् सदाधार पृथिवीन्द्यावदेवां कस्मै देवाय हविषा विधेम नाभ्यै नमः मीडुष्टमस्वतमसवानस्तमनाभव परमे वृक्षाय संधाय कृत्तिमसानादिर्विनाकमिप्रदागहे कट्यै नमः ये भूतानामधिपतयो शिखासक्कवर्तिनः तेषाकं सहस्रयोजने वदन्वान् निर्मसि गुह्याय नमः येन्ने सुविद्यन्ति पात्रेषु दोजनानो तेषाकं सहस्रयोजने वदन्वान् निर्मसि अण्डाभ्यां नमः सस्रा जातवेदाः अक्षरं परमं पदं वेदानागुंसर उत्तमं जातवेदसे सरसि माता ब्रह्मभूर्भुवस्तु वरोम् अपानाय नमः अभूपस्पृश्य मानो महान्तमसमानोर्भकं मानवक्षन्तमसमानवक्षितं मानवधे पितरम्मोदमानमृजामानस्तनवो रुद्ररीरिषः पूर्वभ्यां नमः एषतेर्द्रभागस्तनुस्वतेनावसेन पुरोमुजवतोदीह्यवदधन्वविनाकहस्तकृत्यवासाः जानुभ्यां नमः सुगं सृष्टदिश्चोमपाबाहुदिद्योर्द्वदन्वा प्रदहिता विरस्ता बृहस्पते व्रतीजारदेन रक्षाः मित्राकम् उपबाधमानः जङ्घाभ्यां नमः विश्वं धूतमुहूर्तं चतुर्मुहूर्ता जातं जायमानं चेत् सर्वोह्येसरुद्रस्तस्मै रुद्राय नमोऽस्तु गुल्भाभ्यां नमः ये बधामद्रक्षज ऐलवृथा युतः तेषां सहस्रयोजने वधन्वान् जन्मसे पादाभ्यां नमः अपोपस्पृश्य अध्यवोचवक्ता प्रथमो देव्यो वृषभो अहेगुष्ठ सर्वाण्यम्मयन सर्वास्त्यासुधान्यः कवचाय नमः नमो बिलिमनेत कवचने नमः श्रुताय च श्रुतसेनाय च उपकवचाय नमः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अधोजयस्य सत्त्वानोऽहं तेभ्यो अकरं नमः तृतीयनेत्राय नमः प्रमुञ्चधन्वनस्तुम्भोजोरार्त्मयोर्जां यास्तते हस्ते शवप्राता भगवोप अस्त्राय हुटो य एतां दस्तपूजाकं हस्तधोर्द्रातस्थिरे तेषां सहस्रयोजने वधन्वान् मध्ये दिग्बन्धः ॐ नमो भगवते रुद्राय ॐ मूर्ध्ने नमः नं नासिकाय नमः ॐ ललाटाय नमः वं मुखाय नमः गं कण्ठाय नमः वं हृदयाय नमः तें दक्षिणहस्ताय नमः रुं वामहस्ताय नमः राम्नाभ्याय नमः यं दादाभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्त्वमां भवोद्भवाय नमः पादाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमः बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतमनाय नमः मनोन्मनाय नमः ऊर्मध्यमाभ्यां नमः अघोरेभ्यो दघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः नमस्तेऽस्तु रुद्ररूपेभ्यः हृदयाय नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् मुखाय नमः ईशानस्त्रविद्यानामीश्वरस्त्रभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवों मूर्ध्ने नमः अस्य श्रीहंसगायत्री स्तोत्रमहामन्त्रस्य आत्मा ऋषिः परमात्मा देवता अव्यक्तगायत्री छन्दः हंसगायत्री वृथा सिद्ध्यर्थे हंसगायत्री जपेन योगः हंसां मुष्ठाभ्यां नमः हंसामुष्ठाभ्यां नमः हंसीं दर्जनेभ्यां नमः हंसो मध्यमाभ्यां नमः हंसेमनामिकाभ्यां नमः हंसो मनिष्ठिकाभ्यां नमः हंसः करतलगर्वष्टाभ्यां नमः हंसां हृदयाय नमः हंसीं हृदये स्वाहा हंसों शिखाय हुट् हंसें गोचायुः हंसों नेत्रत्रयाय भौषट् हंसहस्राय हुट् भूर्भुवस्तुवरोमिदिग्बन्धः ध्यानम् गमागमस्थं गगनादिशून्यं चिद्रूपदेहं तिमिरापहारं पश्यामि ते सर्वजनान्तरस्थं नमामि हंसं परमात्मरूपं हंसः परमहंसस्त्वहं हंसः हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् तथा सम्पुटीकरणं कुर्यात् ॐ भूर्भुवस्सुवः ॐ त्रातारविन्द्रमवितारविन्द्रं हवे हवे स्वहवकं स्वरविन्द्रं ध्रुवेण शक्रमुरहोतमिन्द्रग्रस्तुनो मघवाधात्विन्द्रः ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे इन्द्राय नमः ॐ भूर्भुवस्सुवः ॐ नं त्वन्नो अग्नेवर्णस्य विद्वान् देवश्च हेडयासिष्टाः यदिष्टवनमस्तु जानवि स्वाब्दे सागंसे प्रमुग्धस्पतो ॐ नमो भगवते रुद्राय नं ॐ आग्नेयदिग्भागे अग्नये नमः ॐ भूर्भुवस्सुवः ॐ
ఓం సుగన్నప్పం తామహయం కృణోతో యస్మిన్ నక్షత్రే మేధిరాజా యస్మిన్నేనమభిహించంత దేవాః తతశ్చ చిత్రం హవిషా యజామ ఓం నమో భగవతే రుద్రాయ ఓం ఓం దక్షిణ దిగ్భాగే యమాయ నమః ఓం భూర్భువస్సువః ఓం హం అసన్వంతమేజమానశ్చేత్యాం నిస్కరస్యాన్వేషే अन्यमस्पतिश्चहात इत्यानमो देवे निरुद्धेभ्यमस्तु ओं नमो भगवते रुद्राय ओं ओं निरुद्धदिग्भागे निरुद्धये नमः ओं भूर्भुवस्सुवः ओं गं तत्त्वायामि ब्रह्मणा वन्दमानस्तदासास्तेजमानः विद्भिः हेडमानो वरुणेः वोब्जरसुकुमसमान आयुः प्रमोषीः ओं नमो भगवते रुद्राय ओं ओं पश्चिमदिग्भागे वरुणाय नमः ओं भूर्भुवस्सुवः ओं ओं आनो नियुद्भिस्थितिनेभिरध्वरं सहस्रनेभिर्वयाहि यज्ञं वायो अस्मिन् हविषमादयस्तु युजं पादसस्तिविस्तदा ओं नमो भगवते रुद्राय ओं ओं वायुविदिग्भागे वायवे नमः ओं भूर्भुवस्सुवः ओं तें वैगुंसमुप्रतेतव मनस्तुनो सुप्रतः प्रजावं दोषेमहे इन्द्राणि देवी सुभगासुपत्नी ओं नमो भगवते रुद्राय तें ओं उत्तरदिग्भागे कुबेराय नमः ओं भूर्भुवस्सुवः ओं वृं तमीशानं निगतस्थस्तु दस्पतिं धियं जिन्वमवसे हूमहे वयं पूषानो यथा वेद सा मथद्रुधे रक्षिता वायुरशब्दस्तस्तये ओं नमो भगवते रुद्राय वृं वं ईशान्य दिग्भागे ईशानाय नमः ओं भूर्भुवस्सुवः ओं द्राम् अस्मे रुद्रामेह नावरोदासौत्रहत्यै प्रहूतो हजोषाः यस्तौषधेस्तु देधाय भद्रेन्द्रज्येष्ठा अस्माकं ओं देवाः ओं नमो भगवते रुद्राय रां ओं ऊर्ध्वदिग्भागे आकाशाय नमः स्योना पृथिवीवानक्षरानिवेशने यच्छानसंप्रधाः ओं नमो भगवते रुद्राय यं ओं अधो दिग्भागे पृथिव्यै नमः ओं भूर्भुवस्सुवः ओं लं नमस्संभवे च मयो भवे च नमस्संकराय च मजस्कराय च नमस्शिवाय च शिवतराय च त्रातारविन्द्रं विदारविन्द्रं हवे हवे सुहवगं स्वरविन्द्रं कुबेर शुक्रमुरहोतविन्द्रगस्तुस्तु न भगवधात्विन्द्रः नमस्संभवे च मयो भवे नमस्संकराय च मजस्कराय च नमस्शिवाय च शिवतराय च ओं नमो भगवते रुद्राय लं ओं पूर्ववस्तूरं पूर्वदिग्भागे ललाटस्थाने श्रीरुद्राय नमः ओं भूर्भुवस्सुवः ओं नम रं नमस्संभवे च मयो भवे नमस्संकराय च मजस्कराय नमस्शिवाय च शिवतराय च तन्नो अग्निर्वर्णस्य विद्वान् देवस्य हेडो मयाहि ज्येष्ठाः यजुष्ठो वन्नितमस्तु जाह्नवी विश्वाब्जसागंसे प्रमुक्तिस्पदो नमस्संभवे च मयो भवे नमस्संकराय च मजस्कराय नमस्शिवाय च शिवतराय च ओं नमो भगवते रुद्राय रमणं पूर्ववस्तुरम् आग्नेयदिग्भागे नेत्रयोस्थाने श्रीरुद्राय नमः ओं भूर्भुवस्सुवः ओं मं नमस्संभवे च मयो भवे नमस्संकराय च मजस्कराय नमस्शिवाय च शिवतराय च सुगन्धं धामभयं कृणोतु यस्मिन् नक्षत्रे मेधिराजा यस्मिन्नेनमभिहिञ्चन्त देवाः ततश्च चित्रं हविषा यजाम नमस्संभवे च मयो भवे नमस्संकराय च मजस्कराय नमस्शिवाय च शिवतराय च ओं नमो भगवते रुद्राय मं ओं पूर्ववस्तूरं दक्षिणदिग्भागे कर्णस्थाने श्रीरुद्राय नमः ओं भूर्भुवस्सुवः भंशं नमस्संभवे च मयो भवे नमस्संकराय च मजस्कराय नमस्शिवाय च शिवतराय च असन्वन्तमैदमानविश्चस्तेनश्चेत्यां निस्करस्यान्वेषे अन्यमस्पतिश्चहात इत्यानमो देवे निरुद्धेभ्यमस्तु नमस्संभवे च मयो भवे नमस्संकराय च मजस्कराय च नमस्शिवाय च शिवतराय च ओं नमो भगवते रुद्राय शम्भं भूर्भुवस्सुवरं निरुद्धदिग्भागे मुखस्थाने श्रीरुद्राय नमः ओं भूर्भुवस्सुवः गं नमस्संभवे च मयो भवे नमस्संकराय च मजस्कराय च नमस्शिवाय च शिवतराय च तत्त्वायामि ब्रह्मणा वन्दमानस्तदासास्ते यजमानो हविर्भिः हेडमानो वरुणेः वोब्जरसुकुमसमान आयुः प्रमोषेः नमस्संभवे च मयो भवे नमस्संकराय च मजस्कराय च नमस्शिवाय च शिवतराय च ओं नमो भगवते रुद्राय यं वं घं भूर्भुवस्सुवरं पश्चिमदिग्भागे बाहुस्थाने श्रीरुद्राय नमः ओं भूर्भुवस्सुवः ओं यं नमस्संभवे च मयो भवे नमस्संकराय च मजस्कराय नमस्शिवाय च शिवतराय च आनो नियुद्भिस्थितिनेभिरध्वरं सहस्रनेभिर्वयाहि यज्ञं वायो अस्मिन् हविषमादयस्तु युजं पादसस्तु विस्तदानः नमस्संभवे च मयो भवे नमस्संकराय च मजस्कराय च नमस्शिवाय च शिवतराय च ओं नमो भगवते रुद्राय यं वं पूर्ववस्तूरं वायुव्यदिग्भागे नासिकास्थाने श्रीरुद्राय नमः ओं भूर्भुवस्सुवः तें सं नमस्संभवे च मयो भवे नमस्संकराय च मजस्कराय नमस्शिवाय च शिवतराय च वैगुंसमुप्रतेतव मनस्तुनो शिवप्रतः प्रजावं दोषेमहे इन्द्राणि देवी सुभगासुपत्नी नमस्संभवे च मयो भवे नमस्संकराय च मजस्कराय च नमस्शिवाय च शिवतराय च ओं नमो भगवते रुद्राय संतें पूर्ववस्तूरम् उत्तरदिग्भागे
हृदयस्थाने श्रीरुद्राय नमः ओं भूर्भुवस्सुवः ह्रुंशं नमस्तम्भवे चमजो भवे नमस्तङ्कराय नमस्कराय नमस्तिवाय च शिवतराय च रमेशानं निगतस्तस्तु दस्पतिं धियं जिन्ममोसे होमहे वयं पूषानो धावेतसा वसद्रुधे रक्षिता आर्धद्वस्तस्तजे नमस्तम्भवे चमजो भवे नमस्तङ्कराय नमस्कराय नमस्तिवाय च शिवतराय च ओं नमो भूतेर्द्राय शम्रुं पूर्ववस्तूरम् ईशान्यदिग्भागे नाभिस्थाने श्रीरुद्राय नमः ओं भूर्भुवस्सुवः रामहं नमस्तम्भवे चमजो भवे नमस्तङ्कराय नमस्कराय नमस्तिवाय च शिवतराय च अस्मे रुद्रामेह नावरोदासौ पुत्रहत्यवृहूतो हयोषाः यस्तमहते स्वदेहाय द्रन्द्रज्येष्ठास्माकं च देवाः नमस्तम्भवे चमजो भवे नमस्तङ्कराय च मजस्कराय च नमस्तिवाय च शिवतराय च ओं नमो भगवते रुद्राय हंद्रां भूर्भुवस्तूरं भूर्ध्वदिग्भागे मूर्धिस्थाने श्रीरुद्राय नमः ओं भूर्भुवस्सुवः यम्लं नमस्तम्भवे चमजो भवे नमस्तङ्कराय नमस्कराय नमस्तिवाय च शिवतराय च स्योनाप्रुजविभवानक्षरानिवेशने यच्छानसर्वप्रदाः नमस्तम्भवे चमजो भवे नमस्तङ्कराय नमस्कराय नमस्तिवाय च शिवतराय च ओं नमो भूतेर्द्राय नम्यं भूर्भुवस्तूरम् अधो दिग्भागे आदयोस्थाने श्रीरुद्राय नमः अतः षोडशाङ्गरौद्रीकरणं कुर्यात् ओं भूर्भुवस्सुवः ओं अं विभूरसि प्रवाह नवरौद्रेणानेकेन बाहिमाग्ने बृहिमामाहिंसेः ओं नमो भगवते रुद्राय अं ओं शिखास्थाने श्रीरुद्राय नमः ओं भूर्भुवस्सुवः ओं आं वह्निरसि हविजवाह नवरौद्रेणानेकेन बाहिमाग्ने बृहिमामाहिंसेः ओं नमो भगवते रुद्राय आं ओं शिरस्थाने श्रीरुद्राय नमः ओं भूर्भुवस्सुवः ओं यं सात्रोऽसि प्रत्येतारौद्रेणानेकेन बाहिमाग्ने बृहिमा मामाहिंसेः ओं नमो भगवते रुद्राय इं ओं मूर्धिस्थाने श्रीरुद्राय नमः ओं भूर्भुवस्सुवः ओं ऐं तुधोऽसि विश्ववेदारौद्रेणानेकेन बाहिमाग्ने बृहिमामाहिंसेः ओं नमो भगवते रुद्राय इं ओं ललाटस्थाने श्रीरुद्राय नमः ओं भूर्भुवस्सुवः ओं उं उसिगसि कवीरौद्रेणानेकेन बाहिमाग्ने बृहिमामाहिंसेः ओं नमो भगवते रुद्राय ओं मुं पूर्ववस्तूरं नेत्रयोस्थाने श्रीरुद्राय नमः नेत्रयोस्थाने श्रीरुद्राय नमः ओं भूर्भुवस्सुवः ओं ॐ अंगारितस्य बम्बारेरौद्रेणानेकेन आहिमाग्निमामाहिंसेः ओं नमो रुद्राय ओं ओं भूर्भुवस्सुवरम् अन्नस्थाने श्रीरुद्राय नमः ओं भूर्भुवस्सुवः ओं रुं अवस्थिरहितवस्त्वान् रौद्रेणानेकेन आहिमाग्निमामाहिंसेः ओं नमो भगवते रुद्राय रुं ओं मुखस्थाने श्रीरुद्राय नमः ओं भूर्भुवस्सुवः ओं रूं सुन्ध्यूरसिमार्जाली योरौद्रेणानेकेन आहिमाग्निमामाहिंसेः ओं नमो भगवते रुद्राय ओं ओं कंठस्थाने श्रीरुद्राय नमः ओं भूर्भुवस्सुवः ओं लुं सम्राटशिकृषा नवरौद्रेणानेकेन आहिमाग्ने बृहिमामाहिंसेः ओं नमो भगवते रुद्राय ओं ओं भूर्भुवस्सुवरं बाहुस्थाने श्रीरुद्राय नमः ओं भूर्भुवस्सुवः ओं लुं प्रसिद्ध्यो शुभोमानवरौद्रेणानेकेन बाहिमाग्ने बृहिमामाहिंसेः ओं नमो भगवते रुद्राय ओं ओं हृदयस्थाने रुद्राय नमः ओं भूर्भुवस्सुवः ओं ऐं मृतक्वाहिनवस्त्वान् रौद्रेणानेकेन बाहिमाग्ने बृहिमामाहिंसेः ओं नमो भगवते रुद्राय ऐं ओं भूर्भुवस्सुवरं नाभिस्थाने श्रीरुद्राय नमः ओं भूर्भुवस्सुवः ओं ऐं असमृष्टो हव्यसो दौरौद्रेणानेकेन बाहिमाग्ने बृहिमामाहिंसेः ओं नमो भगवते रुद्राय ऐं ओं कटिस्थाने श्रीरुद्राय नमः ओं भूर्भुवस्सुवः ओं ओं अर्धधामासे सुवर्ज्योतिरौद्रेणानेकेन आहिमाग्ने बृहिमामाहिंसेः ओं नमो भगवते रुद्राय ओं ओं ऊरुस्थाने श्रीरुद्राय नमः ओं भूर्भुवस्सुवः ओं औं ब्रह्मज्योतिरसि सुवर्धामारौद्रेणानेकेन आहिमाग्ने बृहिमामाहिंसेः ओं नमो भगवते रुद्राय औं ओं जानुस्थाने श्रीरुद्राय नमः ओं भूर्भुवस्सुवः ओं अं अजोश्चैकभाद्रौद्रेणानेकेन बाहिमाग्ने बृहिमामाहिंसेः ओं नमो भगवते रुद्राय अं ओं जङ्घयोस्थाने श्रीरुद्राय नमः ओं भूर्भुवस्सुवः ओं अहः अहिरसि बुध्निजौरौद्रेणानेकेन आहिमाग्ने बृहिमामाहिंसेः ओं नमो भगवते रुद्राय ओं पादयोस्थाने श्रीरुद्राय नमः त्वगस्ति
गतैः गतैः सर्व सर्व पापैः पापैः प्रमुच्यते समुच्यते सर्व सर्वभूतेषु भूतेषु अपराजितो भवति ततः भूत प्रेत पिशाच बद्ध ब्रह्म राक्षस यक्ष यमदूत शाकिनी डाकिनी सर्पस्वापद तस्कर ज्वर उपद्रव अपघाताः सर्वे ज्वलन्तं पश्यन्तु मां रक्षन्तु मम कुटुम्बानां रक्षन्तु ॐ ब्रह्मात्मन्वद श्रूयता तदकामयत समात्मना भक्त्येयेति आत्मन्नात्मनित्यामन्त्रयेत तस्मै दशमकं होत प्रत्यशृणोत स दशहोतो भवतो दशहोतो हवैनामैषः तं वा एतं दशहोतकं हन्तं दशहोतेत्याचक्षते वरोक्षेण वरोक्षप्रिया विह देवाः आत्मन्नात्मनित्यामन्त्रयेत तस्मै सप्तमकं होत प्रत्यशृणोत स सप्तहोतो भवतो सप्तहोतो हवैनामैषः तं वा एतं सप्तहोतकं हन्तं सप्तहोतेत्याचक्षते वरोक्षेण वरोक्षप्रिया विह देवाः आत्मन्नात्मनित्यामन्त्रयेत तस्मै षष्टकं होत प्रत्यशृणोत स सिद्धहोतो भवतो सिद्धहोतो वैनामैषः तं वा एतं सिद्धहोतकं हन्तं सिद्धोदेत्याचक्षते वरोक्षेण वरोक्षप्रिया विह देवाः आत्मन्नात्मनित्यामन्त्रयेत तस्मै पञ्चमकं होत प्रत्यशृणोत स पञ्चहोतो भवतो पञ्चहोतो वैनामैषः तं वा एतं पञ्चहोतं हन्तं पञ्चहोतेत्याचक्षते वरोक्षेण वरोक्षप्रिया विह देवाः आत्मन्नात्मनित्यामन्त्रयेत तस्मै चतुर्थकं होत प्रत्यशृणोत स चतुर्होतो भवतो चतुर्होतो वैनामैषः तं वा एतं चतुर्होतकं हन्तं चतुर्होतेत्याचक्षते वरोक्षेण वरोक्षप्रिया विह देवाः तमब्रवीत् त्वं वै मेनेतिष्ठकं होत प्रत्यस्रोषेः त्वयैनाख्यातार इति तस्मान्नहैनागुश्चतुर्होतार इत्याचक्षते तस्मास्तु स्रोषु पुत्रानागमुर्जितमः निर्दिष्टो हर्जितमः निर्दिष्टो ब्रह्मणो भवति य एदं वेद चात्मरक्षा कर्तव्याः अधः स्वसङ्कल्पान् कुर्यात् చెప్పినప్పుడు ఓం ఏనేదం భూతం భువనం భవిస్తత్ప్రగృహీతమూర్ధేన సర్వం येन यज्ञस्त्रायते सप्तहोता तन्मे मनस्तव संकल्पमस्तु येन कर्माणि प्रथमं दधीरयतो वाचामनसाचार्यन्ते यस्तमितं मनस्थञ्चरं च तन्मे मनस्तव संकल्पमस्तु येन कर्माण्यपुसो मनीषिणो यज्ञे गुणसन्विदेशधीराः यदपूर्वं यक्षमन्तं प्रजानां तन्मे मनस्तव संकल्पमस्तु यत्र ज्ञानमत यतो दृशश्चद्योतिरन्तरमृतं प्रजासो यस्मानृते किञ्चन कर्म क्रियते तन्मे मनस्तव संकल्पमस्तु सुसारधरस्त्वान् वयं मनुष्यान् मे नियुते वसुभिर्वाजिनेवान् उत्प्रदिष्टं निचरं निविष्टं तन्मे मनस्तव संकल्पमस्तु यस्मिन्नतस्थामयोगं यस्मिन्मर्दिष्टा रसनाभाविभाराः यश्चिद्गश्चित्तकं सर्वमोतं प्रजानां तन्मे मनस्तव संकल्पमस्तु यत्र षष्ठमृतकं सुवीर्यं यज्ञस्य उक्षिमनवनावमायं दशपञ्चात्रिकं शतं यत्परं तन्मे मनस्तव संकल्पमस्तु यज्जागृतो दूरमुदयति सर्वं तत्त्वस्य देवेति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनस्तव संकल्पमस्तु येनेदं विष्णुमिगतो बुभुवय देवापि महतो जातवेदाः तदेवाग्निसद्वायुस्तूर्यश्चन्द्रमास्तन्मे मनस्तव संकल्पमस्तु येन द्यौः पृथिवीचान्तरिक्षं च ये पर्वताः प्रतिशो दिशश्च येनेदं जगद्व्याप्तं प्रजानां तन्मे मनस्तव संकल्पमस्तु ये मनो हृदयं नेते देवाय दिव्या आपो ये सूर्यरश्मिः ये स्तोत्रे चक्षुषि सञ्चरञ्जं तन्मे मनस्तव संकल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं चेदं सूक्ष्मं ज्ञेयं तन्मे मनस्तव संकल्पमस्तु एका च दशसहस्रं च आयुतं च विविधं च प्रेतं च अर्भुतं च निर्भुतं च तन्मे मनस्तव संकल्पमस्तु ये पञ्चपञ्चादशशतकं सहस्रमितं निर्भुतं च ये अग्निचित्तेष्टकास्तागं शरीरं तन्मे मनस्तव संकल्पमस्तु वेदाहमेदमृतं महान्तमादित्यवर्णं तमसः परस्तात् यस्यजोनिं दरिपश्यन्ति धीरास्तन्मे मनस्तव संकल्पमस्तु यस्येतं धीराः पुरन्ति कवचो ब्रह्माणमेदं स्वामदमिन्दं स्थावरं लिङ्गमं दिवराकाशं तन्मे मनस्तव संकल्पमस्तु परात्प्रदं जयवातत्पराश्च यत्परं यत्परात्प्रदो ज्ञेयं तन्मे मनस्तव संकल्पमस्तु परात्प्रदं धर्मात्परात्प्रदोरेः यत्परात्प्रदो देशं तन्मे मनस्तव संकल्पमस्तु या वेदादिशगायत्री सर्वव्यापी महेश्वरी अर्घ्यजुष्टामाधरवेश्च तन्मे मनस्तव संकल्पमस्तु यो वै देवं महादेवं प्रेतः प्रणवस्तुतिः यस्तर्वेसरवेदेश्च तन्मे मनस्तव संकल्पमस्तु प्रेतः प्रणव ओङ्कारमणं बृहोत्तमम् ओङ्कारमणमात्मानं तन्मे मनस्तव संकल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते ह्यजमीश्वरः
अकायो निर्गुणोह्यात्मा तन्मे मनस्तव संकल्पमस्तु गोभिर्दुष्टं दिनेन ह्याविषाय बलेन च प्रजेजापतिभिः पुष्कराक्षं तन्मे मनस्तव संकल्पमस्तु त्र्यम्बकं यजामहे गन्धमुष्टवर्धनं प्रवारकमे वन्दनान् मृत्योर्क्षमामृतात् तन्मे मनस्तव संकल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदं तन्मे मनस्तव संकल्पमस्तु कैलासशिखरावासमेवद्गृहसंस्थितं नीलकण्ठं नेत्रं च तन्मे मनस्तव संकल्पमस्तु विश्वतश्चक्षुर विश्वतो मुखो विश्वतो हस्त उत विश्वतस्पाद तं बाहुभ्यामुपदम्बदत्रैर्द्यावा पृथिवी जनयन्देवेकस्तन्मे मनस्तव संकल्पमस्तु पितुरा वेदानधीयेत सर्वशास्त्रमजिम्मितः इतिहासपुराणानां तन्मे मनस्तव संकल्पमस्तु मानमहान्तवदमानोर्भकं मानवक्षन्तवदमानवक्षितं मानावधेयपितरं वातमाहमृजामानस्तनव रुद्ररेरिशस्तन्मे मनस्तव संकल्पमस्तु मानस्त्वगजनयमानायुष्मानोघोषमानोऽस्वे श्रीरसः वीरान्मानोर्द्रभामितोवधैरविस्पं तो नमसा विधेमते तन्मे मनस्तव संकल्पमस्तु अर्धकं सत्यं परं ब्रह्म पुरुषं कृष्णमिङ्गलम् ऊर्ध्वरेदं रूपाक्षं विश्वरूपाय जवे नमो नमस्तन्मे मनस्तव संकल्पमस्तु तद्रुद्राय प्रत्येतसे मेरुष्टमाय दव्यसे ओशेम हन्तमं हृदे सर्वोह्येशरुद्रस्तस्मै रुद्राय नमोऽस्तु तन्मे मनस्तव संकल्पमस्तु ब्रह्मजिज्ञानं प्रथमं प्रस्ताद्धेमतस्तुरुतो वेनहावः स बुद्ध्या होमास्य विष्टादस्तयोने मसदस्तविवस्तन्मे मनस्तव संकल्पमस्तु महदस्तविवस्तन्मे मनस्तव संकल्पमस्तु अचिन्त्यञ्चावनमेजञ्च व्यक्त्यावितरञ्जतो सूक्ष्मे मनस्तव संकल्पमस्तु प्राणतोनुशतमहेत्वकेद्राजाजगतो बभूव य एषे अश्चत्तिपदस्पदकस्मै देवाय अविशा विधेमदन्मे मनस्तव संकल्पमस्तु य आत्मदावलदाय स्विष्टोपासते परिसमस्य देवाः यस्य छायावर्धमिस्तमूर्तिकस्मै देवाय अविशा विधेमदन्मे मनस्तव संकल्पमस्तु अन्दद्वारान्दराधन्तपुष्टां गृहिणीम् ईश्वरीं दामिह पक्वजेस्त्यं तन्मे मनस्तव संकल्पमस्तु यो रुद्रोऽग्नौ योऽप्सु योहदिशियोरुद्रो विश्वा भुवना विवेहतस्मै रुद्राय नमोऽस्तु तन्मे मनस्तव संकल्पमस्तु नमकञ्चमकञ्चैव पुरुषसूक्तं च यद्विदुः महादेवं च तत्तुल्यं तन्मे मनस्तव संकल्पमस्तु य इदकं शिवसङ्कल्पकं सदाब्जायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनस्तव संकल्पमस्तु ॐ नमो भगवते शिवसङ्कल्पकं हृदयाय नमः ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रवासभूपं स्तुता उत्पातदिष्टदिशाङ्गलमृत एवेदं सर्वं भोर्मिश्चभव्यमुतामृतस्येषाणः जन्नेनातिरोहति एतावानस्तमहिमाधवब्जायागुश्चूर्धावादोऽस्य विश्वाभूतानि द्विपादश्चामृतं द्विपादोर्ध्वदे त्रिधावादोऽस्य हवात्मः सनेव तस्मान् विराजयत विराजोऽधिपूर्जः जातोच्चरिष्यत पश्चात् भूमि उदो पुरुषेण हविषा देवा यज्ञमतन्मता सन्तोष्य सीदाद्यं ग्रीष्म इद्मस्तरद्यभिः सप्तास्यासन्नवृतजहादिस्तप्तसमितकृताः देवादित्यज्ञं तन्वानाः अभद्रन्मुरसं वसुन्दं यज्ञं रहि सुप्रोक्षन्नवृतं जातं कृतः तेन देवा ऐदं तथा अध्यार्षयश्चेदस्मां जिज्ञास्तरहुतः अमृतं बृहदात्यमुसोगुष्ठागुश्चक्रेवादिव्यानारण्यान् ग्राम्याश्चे तस्मान् जिज्ञास्तरहुतः तस्तामान् जिज्ञिरे छन्दागुंसे जिज्ञिरे तस्माद् तस्मादस्मादस्वाजायन्त एके च वयाततः गावो ह जिज्ञिरे तस्मात् अजावजः यत्पुरुषं नेदतोहगतथा विकल्पयन् महङ्गमस्य को बाहो का गोरोपादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुरन्यकृतः गुरुरेस्य द्वैश्च हवद्व्यागं सूत्रो जायता चन्द्रमामृतो जातः चक्षुस्तूर्यो जायता मुखादिन्द्रश्चाग्निश्च प्राणान्तारजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौसमवर्तता अभ्यां भूमिरस्त्रोत्रा तथा लोकागुम् अकल्पयन् वेदाहमेतमृतं महान्तमादित्यवर्णमस्तु भारे सर्वान् रूपाणि विजित्य धीरः नामानि कृत्वाभ्यो निदास्ते धातावरस्ताद्यमदाजहाराजकृप्र विद्वान् प्रतिशस्त्रसहस्रहातमेवं विद्वान् वर्तहे भवति नान्यपन्थायनाय विद्यते यज्ञेन यज्ञमेदं च देवास्तान् धर्मान् प्रथमान्यासनदेहनाकं न हिमानस्तं देत्र पूर्वे साध्यास्तं च देवाः ॐ नमो भगवतेर्द्राय पुरुषसूक्तकं हरिः स्वाहा द्व्यस्तम्भूत पृथिवीरसाश्च विश्वकर्मणस्तमवर्ततादिदश्चत्वष्टा विदधद्रोहमेदितत्पुरुषस्त्रिष्टमाजानमग्रे वेदाहमेतमर्थं महान्तम् आदित्यवर्णं नमस्तपरस्तादुतमेवं विद्वान् वर्तहे भवति नान्यत्पन्था विद्यते जनाय वर्जावतिष्ठतिगर्भे अन्तः जायमानो बहुधा विजायजतस्थिराः परिजानं जयो नमरेजेनामनमिच्छन्ति वेदधाय देवेभ्यः आदवतयो देवानां दुरोहितः पूर्वोजो देवेभ्यो जातः नमोर्चाय ब्राह्मणे ऋषं ब्राह्मञ्जनयं दः देवाग्रे तद्ब्रुवन्नस्त्वैवं ब्राह्मणो विद्यात् तस्य देवासन्वसे हरीश्च लक्ष्मीश्च पत्न्योः रात्रे वार्ष्वे नक्षत्राणि रूपमस्तुनो जातम् इष्टं मनिशाना मम मनिशाना सर्वं मनिशाना ॐ नमो भगवतेर्द्राय उत्तरनारायणकं शिखायै वसतु आशुष्यशानो वृषभो न युग्मो गणा गणः क्षोभनश्चरशनीनां संक्रन्दनो निमिषेण जिष्णु संक्रन्दनो निमिष एकवीरशतकं सेनादयस्थागमिन्द्रः संक्रन्दनेन निमिषेण जिष्णुना युत्कारेण दुष्यवनेन दृष्टुना रजिन्द्रेण ये ततस्तहध्वं युधो न रैसुहस्तेन वृष्णा सैसुहस्ते शनिसङ्गिभिर्विशेषकुश्रेष्ठा सैत इन्द्रो गणेन सकं दृष्टदुश्चोमपाबाहुशद्योर्ध्वदन्वा
प्रतिहिताभिरस्ता बृहस्पते वृदीयार्धेन रक्षोहामित्रागं अपबाधमानः प्रभञ्जन्धेना प्रवृणो यथार्यन्नस्माकमेध्यवितारधानां गोत्रविधं गोविदं वज्रबाहुं जयन्तमज्ञप्रवृणन्तमोजसा हिमगुं स जातानुवेरयध्वमिन्द्रगुं सखाजोनसकुम्रवध्वं फलविज्ञायस्तविरप्रवीरस्सहस्वानुवाजे सहमान उग्रः अभिवीरोऽपि सत्त्वा सहोजाजेत्रमिन्द्ररथमादिष्टगोवितो अभिगोत्राणि सहसा गाहमानो दाजो वीरस्तमन्युरिन्द्रः दृश्यवनपृतनाषाढयुध्योऽस्माकगुंसेन अवतु प्रयुश्चो इन्द्र आसां नेता बृहस्पतिर्दक्षिणा यज्ञप्रेतु सोमः देवसेनानामविभञ्जतीनां नियन्तीनां मरुतो यन्त्वग्रे इन्द्रश्च वृष्णो वरुणश्च राज्ञादित्यानां मरुतागुं सिद्धवुग्रं महामनसां भवनच्छवानां घोषो देवानां प्रेतामुतस्थात् अस्माकमिन्द्रस्तमृते ध्वजेस्मस्माकं या इसवस्तादयन्तु अस्माकं वीरा उत्तरे भवं तस्मानुदेव अवताहवेषु उद्धरसे मघवन्नायुधानुस्तत्त्वनां मामकानां महागुंसि उद्रुत्रहन् वाजिनान्युत्रुधानां जेतामेधु घोषः उपप्रेतजेता नरस्थिरावस्थन्तु बाहवः इन्द्रो वस्त्रमयच्छत्वना दृश्या यथा सथा अवसृष्टा परावतसरव्ये ब्रह्मसगुंसिता गच्छामित्रान् प्रविशमैषां कञ्चनोच्चिसः वर्माणि ते वर्मविश्चादयामि सोमस्त्वा राजा मृदेनाभिवस्तां पुरोर्वरीयो वरिवस्ते स्वयं तन्त्वा अनुमदन्तु देवाः यत्र बाणास्तम्पतन्ति कुमाराभिषिका इव इन्द्रो नस्तत्र वृत्रः विश्वाः शर्म यच्छतु असुरानजयन्ततप्रतिरथस्य प्रतिरथत्वं यदप्रतिरथं द्वितीयो होतान्वाः प्रत्येव तेन यजमानो भ्रातृव्यां नियत्यथ अनभिजितमेवाभिजेहितसर्चं भवति दशाक्षरा विराजे मूलोको धृतावनयोर्लोकयोर्विदृप्त्या धवदशाक्षरा विराडन्नं विराड्विराज्ये वान्नाद्ये प्रतिष्ठत्य सदैववान्तरिक्षमन्तरिक्ष इवाग्नेद्रमाग्नेद्रे ॐ नमो भगवते रुद्राय आशुश्चिशानो प्रतिरथं कवचायुहुम् प्रतिपूरुषमेककपालां निरोपत्येकमतिरिक्तं यावन्तो गृह्यास्पस्तेभ्यः कमकरं शोनागुं शर्मासि शर्म यजमानस्य शर्ममे यच्चैक एव रुद्रो न द्वितीया यतस्थाकुस्ते रुद्रपशुं तं जुषस्त्वैषते रुद्रभागसहस्रस्त्राम्बिकया तं जुषस्त्वभेषजं गवेश्वाय पुरुषाय भेषजमधो अस्मभ्यं भेषजिगुं सुभेषजं यथा सते सुखं मेषाय मेश्च अवाम्ब रुद्रमदिमह्यवदेवं त्र्यम्बकं यथा नस्त्रे सक्करत्यथा नो वश्च सक्करत्यथा न पुष्पतक्करत्यथा न व्यवसाय जातो त्र्यम्बकं यजामहे सुगन्धं वष्टिवर्धनं प्रवारुकमेव बन्धनान् मृत्योर्मुक्ष्यमामृतातो एषदेर्द्रभागस्वतेनावसेन रोमोजवतो दीह्यवधन् भावनाकहस्तकृत्यवासाः प्रतिपूरुषमेककपालां निरोपते जाता एव प्रजा रुद्रां निरपतेते एकमतिरिक्तं दिनिश्चमान एव प्रजा रुद्रां निरपतेते एककपाला भवन्ति एकदेव रुद्रं निरपतयते नाभिघारयते यदभिघारयेतो अन्तरवचारणकं रुद्रं कुर्यात् एकोल्मुखेन यन्ते रुद्रस्य भागधेयम् इमां निशं यन्ते एषा वै रुद्रस्थितिको स्वायामेव दिश रुद्रं निर्वतयते रुद्रो वा वसुकायाहुत्येनाधिष्ठता असौ ते पशुरिति निर्दिशेद्यं दिश्यात् इमेव द्वेष्टि नमस्मै पशुं निर्दिशति यदि न दिश्यात् आकुस्ते पशुरुति ब्रूयात् अग्राम्यान् पशून् हिनस्ति आरण्यान् चतुष्पथे जुहोति एष वा अग्नीनां तद्भीषो नाम अग्निवत्येव जुहोति मध्यमेन वर्णेन जुहोति सृभ्येषा अधो खलु अन्तमेनेव होतव्यम् अन्तत एव रुद्रं निर्वदयते एषदेर्द्रभागसहस्रस्राम्बिकयेत्याह शरद्वाश्चाम्बिकास्त्वसा तया वा एष हिनस्ति निगुं हिनस्ति तयैवेनगुं सह समयते वेषजङ्गव इत्याह यावन्त एव ग्राम्याः पशवः तेभ्यो वेषजं करोति अवाम्ब रुद्रमदमहेत्याह आशिषमेवैतामाशास्ते त्र्यम्बकं यजामः इत्याह मृत्योर्मुक्षीमामृतादिति वा वैतदाः उत्किरं ते भगस्य लेप्सन्ते मूते कृत्वा हजन्ते यथा जनं यते वशं करोति तादृगेव तत् एषदेर्द्रभाग इत्याह निरवत्यै अप्रतीक्षमायन्ते अपः परिषिञ्चते रुद्रस्यान्तर्हित्यै
प्रभा एतेऽस्माल्लोकाच्यवन्ते ये त्र्यम्बकैश्चरन्ते आदित्यं दुरन्तु नरेत्य निर्वपते इयं वा अदितिः अस्यामेव प्रतिष्ठन्ते बिभ्राडबृहद्वति सौम्यं मध्वा यर्दद्दिज्ञवता विहृतं वातजोतो योभिरक्षतिस्मनः प्रजाः पुपोष बहुधा विराजते ॐ नमो भगवते रुद्राय प्रतिपूर्षं बिभ्राडति नेत्रत्रयाय वौषटो ओम त्वमग्ने रुद्रोऽसुरो महो दिवस्तकुं सिद्धोमार्तं दृक्ष एषसे संवातेररुणेराशिसंगयस्त्वं दोषा ऋतप्पासि नुत्मना आवो राजानवद्वरस्य रुद्रगुं होतारगं सत्येजगुं रोदस्योः अग्निं दुरातनयत्नोर्जित्ताधिरञ्जरूप मवसे गुणध्वम् अग्निर्होतानिससादाय जीजानुपस्ते मातुस्तरभावलोके विवाकविः पुरनिष्ठः ऋतावाधर्ताकृष्टे नाम तमद्य इद्दः साध्वीमकर्देववीतिन्नोऽद्या यज्ञस्य जिह्वा विजामगुह्यां स आयुरागास्त्रभिर्वसानो भद्रामकर्देवहूतिन्नो अद्या अक्रन्ददग्निस्तनयन्निवद्योः क्षामानेर्हद्वेरधस्तमञ्जन् सद्यो जिज्ञानाविहेमिब्धाख्यता रोदसे भानुनाभात्यन्तः देवसोनवर्वनेकहोदर्दोषावस्थो रेरिरे यज्ञिजासः क्षामेव विश्वाभुवनानि यस्मिन्सकं सौभगानि दरे पावके तुभ्यं ताङ्गिरस्तमविश्वास्तुक्षुतयपृतको अग्ने कामाय ये मरे अस्यामदं कामग्ने तवोत्यस्याम रजिगुं रेवस्तु वीरम् अस्यामवाजमभिवादयं चोऽस्यामभ्युम्नमजराजरन्ते श्रेष्ठं यविष्टभारताग्ने दिमन्तमाभरा वसो पुरस्पृहकं रजं सस्थितानस्तन्यदोरोचनस्तादिरेभिर्नद्विरिविष्टः यप्पावकप्रुतमः पुरोणे प्रधोन्यग्निरनुजाति भर्वन्न आयुष्ठे विश्वतो दशदयमग्निर्वरेण्यः मनस्ते प्राण आयति परायक्ष्पकं सभामिते आयुर्ता अग्ने हुशोदुषानो कृतप्रतीको कृतयो निरेति वृतं वेत्वा वसुतार्गव्यं पितेव पुत्र विरक्षतादिमं तस्मै ते प्रतिहर्यते जातवेदविचर्शने अग्ने जनामसुष्ठितं दिवस्परिप्रथमं यज्ञेऽग्निरस्मद्वितीयं जातवेदाः तृतीयमप्सुनमनाय श्रीमन्धान एनं नरदेस्वादेः ऋचिप्पावकवं जोग्ने बृहद्विरोचसे त्वं कृते विराहुदः दृशानो रुक्मरुव्याविद्योदनुमरुषमायुश्रीरुजानः अग्निरमृतो भवत्वजोभिर्जिदेनं दिवर्जनेस्तुरेताः आयतिसेर्वटं तेज आनुर्चिचरेतोनिसिक्तं जोरभीके अग्निस्तिर्दवनवत्यं वानभ्युस्वाधियं जनेस्तोदयश्च सतेजीयसावनसात्वोत उदशिक्षस्वभक्त्यस्य शिक्षोः अग्ने राजोर्नवश्च प्रभूतो भूजामते सुष्टुतेस्तवस्वः अग्ने सहन्तमावरब्जुम्नस्य प्रासहार्यं विश्वायश्चर्शनेरभ्यासावाजेषु सासहत तमग्ने वृतनासहकं रयङ्मदः स्वापरा त्वं हि सत्योद्भुतो दातावाजस्य गोमतः मुक्षान्नाय वशान्नाय सोमपृष्ठाय वेदसे स्तोम एर्विधेमाग्नये पद्माहि सोनश्चिद्वसद्वा चक्रे अग्निर्जनुषात्मान्नं सत्वर्णवोर्धनवोर्जन्धा राजेव जर्घेक्षे संतः अग्न आयोगमुषुभवस आसुवर्तिमसञ्चनः आरेभादस्वदुच्छनाम् अग्ने भवस्वस्वभास्मवर्तस्तु वीर्यं तत्पोषकं रजं मजे अग्ने पावकरोति सा मन्त्रया देवदिक्पजा आदेवानुवक्षियक्षिता सनः पावकदे देवोऽग्ने देवागुंहावः उपयज्ञगुं हविश्चनः अग्निस्सुजिवृहतमस्सुचर्विप्रसुचक्विः सुचेरोचताहुतः उदग्नेस्यस्त्वसक्राप्राजं तैरते तवत्योदेगुश्चर्चयः तमग्ने रुद्रोऽसुरो महोदिवः रघुंसिद्धोमार्दं दृक्ष एषिते संवादेररणेराशिसंयजः संभूषादतप्पासिनुत्मना देवादेवेषु स्त्रेध्वं प्रथमाद्वितीयेषु स्त्रेध्वं तृतीया तृतीयेषु स्त्रेध्वं तृतीयाषु तृतीयेषु स्त्रेध्वं चतुर्थाः पञ्चमेषु स्त्रेध्वं पञ्चमा षष्ठेषु स्त्रेध्वं षष्ठाः सप्तमेषु स्त्रेध्वं सप्तमाष्टमेषु स्त्रेध्वं अष्टमा नवमेषु स्त्रेध्वं नवमा दशमेषु स्त्रेध्वं दशमा एकादशेषु स्त्रेध्वं एकादशा द्वादशेषु स्त्रेध्वं द्वादशास्त्रयोदशेषु स्त्रेध्वं त्रयोदशाश्चतुर्दशेषु स्त्रेध्वं चतुर्दशाः पञ्चदशेषु स्त्रेध्वं पञ्चदशाष्टोदशेषु स्त्रेध्वं षोडशाः सप्तदशेषु स्त्रेध्वं सप्तदशाष्टादशेषु स्त्रेध्वं अष्टादशा एकान्नविगुंसेषु स्त्रेध्वं एकान्नविगुंसाविगुंसेषु स्त्रेध्वं विगुंसा एकविगुंसेषु स्त्रेध्वं एकविगुंसा द्वाविगुंसेषु स्त्रेध्वं द्वाविगुंसास्त्रिजविगुंसेषु स्त्रेध्वं त्रिजविगुंसाश्चतुर्विगुंसेषु स्त्रेध्वं चतुर्विगुंसाः पञ्चविगुंसेषु स्त्रेध्वं पञ्चविगुंसाश्चतुर्विगुंसेषु स्त्रेध्वं चतुर्विगुंसाः सप्तविगुंसेषु स्त्रेध्वं सप्तविगुंसाष्टाविगुंसेषु स्त्रेध्वं अष्टाविगुंसा एकान्नत्रिगुंसेषु स्त्रेध्वं एकान्नत्रिगुंसास्त्रिगुंसेषु स्त्रेध्वं त्रिगुंसा एकत्रिगुंसेषु स्त्रेध्वं एकत्रिगुंसा द्वात्रिगुंसेषु स्त्रेध्वं द्वात्रिगुंसास्त्रिगुंसेषु स्त्रेध्वं देवास्त्रिरेकादशा तिस्त्रिजस्त्रिगुंसाः उत्तरे भवत उत्तरवर्त्मान उत्तरहत्वानः यत्काम इदं जुहोमि तन्मे समृध्यतां यज्ञुश्याम कृतयोरयेनाम् भूर्भुवस्व स्वाहा ओं नमो भगवते रुद्राय त्वमग्ने शतरुद्रेयमित्यस्त्राय भटो भूर्भुवस्वरोमदिग्बन्धः ध्यानं
सत्यो जातं प्रपद्यां सत्यो जाताय वै नमो नमः भवे भवेनादिभवे भवस्तु मां भवोद्भवाय नमः कामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलिविकरणाय नमः बलविकरणाय नमः बलाय नमः बलप्रमथनाय नमः सर्वभूतमनाय नमः मनोन्मनाय नमः घोरेभ्यो घोरघोरेभ्यः सर्वेभ्यः सर्वेभ्यः नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानस्त्रविद्यानामीश्वरस्त्रभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो मेधा साष्टाङ्गनमस्कारान् कुर्यात् చేస్తారా చేయగలుగుతారా ఇంకో లేస్తా ఒక 5 నిమిషాలు నడుము పట్టేసిందా నడుమేం పట్టలే నీరసమా నీరసమేం లేదు నీరసం ఉండదు తినకపో పూట తినకపోయినా నీరసం కానీ ఏంటంటే కూర్చున్నాను కదా కూర్చోవడం నడుములో కొంచెం లాగినట్టు అవుతుంది అంతే నా పరిస్థితి అదే గంట సేపు కన్నా కూర్చోయాము సూర్య నమస్కారాలు 9 చేయాలి 8 చేయాలి సాష్టాంగ నమస్కారం కొంచెం వెనక్కి వెళ్తే ఓం हिरण्यगर्भस्तमवर्तताग्रे भूतस्य जातः प्रतिरेक आसीत् तथाधार पृथिवीञ्जामुते मां कस्मै देवाय हविषा विधेम भगवान् शङ्करस्वामिने नमः पुरसा नमस्कारान् समर्पयामि यप्रानतो निविशतो महित्वैकैत्राजादिकतो बभूव य एषे अश्चत्युपदश्चतुष्पदः कस्मै देवाय हविषा विधेम भगवान् शङ्करस्वामिने नमः शिरसा नमस्कारान् समर्पयामि ॐ ब्रह्मजिज्ञानं प्रथमं दुरस्ताद्विषीमधस्तु रुचो वेन आवह स बुद्धिया उपमाश्च विष्टास्ततश्च योने वसतश्च विवह भगवान् शङ्करस्वामिने नमः दृष्ट्या नमस्कारान् समर्पयामि हेद्यौः पृथिवी च न इमं यज्ञं विमिक्षितां विवृता नो भरेमभिः भगवान् शङ्करस्वामिने नमः मनसा नमस्कारान् समर्पयामि ॐ उपस्वासय पृथिवे मतद्यां मरुत्रादे मरुदां मिष्टितं जगतो तदुन्दुवेहजोरिन्द्रेण देवैद्धोराद्धवीज अपधेत शत्रूनो भवानि शङ्करस्वामिने नमः वचसा नमस्कारान् समर्पयामि ॐ अग्नेन य सुपधाराय अस्मान् विश्वानि देव वजुनानि विद्वान् योज्यस्पञ्जुहरान् मे नमो भूयिष्ठान्ते नम भक्तिं विधेम भगवान् शङ्करस्वामिने नमः तद्भ्या नमस्कारान् समर्पयामि ॐ याते अग्ने रुद्रयातनोस्तया नः पाहि तस्यास्ते स्वाहा याते अग्नेयासया रजासया हराशया धमोर्वसिष्ठा गह्वरेष्टो ग्रह्मुचो अपावधेयं द्वेषम्मुचो पावधे कुस्वाहा भगवान् शङ्करस्वामिने नमः कराभ्या नमस्कारान् समर्पयामि ॐ इमं यमप्रस्तरमाहिषेदाङ्गिरोभिः विदर्भिस्संविधानः आत्वा मन्त्राः कविशस्तापहं ते नारायन् अभिषामादयस्वा भगवान् शङ्करस्वामिने नमः कर्णाभ्या नमस्कारान् समर्पयामि ॐ उरसा शिरसा दृष्ट्या मनसा वचसा तथा पद्भ्यां कराभ्यां कर्णाभ्यां प्रणामोऽष्टाङ्ग उच्यते भगवान् शङ्करस्वामिने नमः साष्टाङ्गनमस्कारान् समर्पयामि अथात्मानकं शिवात्मानकं श्रीरुद्ररूपिणमेवं ध्यायेत् शुद्धस्फटिकसङ्कासं त्रिनेत्रं पञ्चवक्त्रकं
गङ्गाधरं दशभुजं सर्वाभरणभूषितं नीलग्रीवं शाङ्कचिह्नं नागयज्ञोपवीतिनं व्याकृतिर्मोत्तरीजं च वरेण्यमुभयप्रदं मण्डलवक्षसूत्राभ्यामन्वितं शूलपाणिनं ज्वलन्तं पिङ्गलराशिकामुद्योतधारिणं वृषस्कन्धसमारूढमुमादेहार्धधारिणम् अमृतेनामृतं हुष्टं दिव्यभोगसमन्वितं दिग्देवतासमायुक्तं सुरासुरनमस्कृतं नित्यं च शास्त्रं शुद्धं ध्रुवमक्षरमव्ययं सर्वव्यापिनमीशानं रुद्रं देवि विश्वरूपिणम् एवं ध्यात्वा द्विजः सम्यक् ततो जनमारभेतो अथातो रुद्रस्नानार्चनाभिषेकविधं व्याख्यास्यामः अयत एव तीर्थे स्नात्वदेत्याहतं वासः परिधाय शुचिः प्रेतो ब्रह्मचारी शुक्लवासास्तस्य अतिकृतिं कृत्वा तस्य दक्षिणप्रत्यक्तेः तन्मुखं स्थित्वा आत्मनि देवता स्थापयेत् प्रतिगणे ब्रह्मा तिष्ठतु आदयोर्विष्णुस्तिष्ठतो हस्तयो हरस्तिष्ठतो बाह्वोरिन्द्रस्तिष्ठतो जठरे अग्निस्तिष्ठतो उदरे हरस्तिष्ठतो हृदये शिवस्तिष्ठतो कण्ठे शिवस्तिष्ठन्तो वक्त्रे सरस्वतिष्ठतो नासिकायोर्वायुस्तिष्ठतो नयनो चन्द्रादित्यो तिष्ठेतां कर्णयोरश्विनो तिष्ठेतां ललाटे रुद्रास्तिष्ठन्तो ऊर्जादित्यास्तिष्ठन्तो शिरसि महादेवस्तिष्ठतो शिखायां रामदेवस्तिष्ठतो पृष्ठे विनायके तिष्ठतो पुरतश्चूले तिष्ठतो पार्श्वयोः शिवाशङ्करौ तिष्ठेतां शिरतो वायुस्तिष्ठतो ततो बहिस्रतोऽग्निज्वालामालाः परिवृतास्तिष्ठन्तो सर्वे स्वङ्गेषु सर्वा देवताः यथास्थानं तिष्ठन्तो यजमानं रक्षन्तु यजमानस्य कुटुम्बानां रक्षन्तु अग्निर्मे वाचिस्थितः हृदये हृदयं मयि చెప్పిన పట్టగా చేస్తుందండి హృదయం మది అహమృతే అమృతం బ్రహ్మణే ఆయుర్మే ప్రాణే స్థిత ప్రాణో హృదయే హృదయం మది అహమృతే అమృతం బ్రహ్మణే సూర్యో మే చక్షు స్థిత చక్షుర్హృదయే హృదయం మది అహమృతే అమృతం బ్రహ్మణే చంద్రమా మే మనసి స్థిత మనో హృదయే హృదయం మది అహమృతే అమృతం బ్రహ్మణే దిశో మే శ్రోత్రే స్థిత శ్రోత్రకం హృదయే హృదయం మది అహమృతే అమృతం బ్రహ్మణే ఆపో మే రసి స్థిత రేతో హృదయే హృదయం మది అహమృతే అమృతం ब्रह्मणे पृथ्वी मे शरीरे स्थिता शरीरकं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणे गोहति वनस्पतयो मे लोमः स्थिताः लोमान् हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणे इन्द्रो मे बले स्थितः बलकं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणे पर्जन्यो मे मूर्धनि स्थितः मूर्धा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणे ईशानो मे मन्यो स्थितः मन्युर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणे आत्मा आत्मनि स्थितः आत्मा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणे पुनर्म आत्मा पुनरायुरागादो पुनः प्राणपुनराकूतमागादो वैश्वानरो रश्मिभिर्वावृधानः अन्धस्तिष्ठत्वमृतस्य गोपाः एवं यथालिङ्गमङ्गानि संहृज्य आराधसमस्तैस्तहुद्दे देवाहरादिभिः आराधनमुक्त्यात्माङ्गुरः त्र्यम्बकं यजामहे सुगन्धं पुष्टिवर्धनं उर्वारुकमे बन्धनमृत्योर्क्षमामृत आदो भगवान् शङ्करस्वामिने नमः आत्मा हम हृदयस्वे सहकृतमुद्भिः पादाय विबलवद्रुणोरपे राजाय शीघ्रं मम हव्याय सर्वम् ईशानमावाहयमित्यावाह्या मण्डलान्तर्गतं हिरण्मयं राजमान उपसंस्कृतं चिन्तयेतमखण्डविग्रहं चिन्तयेन्मृतसहस्रसेवितं शङ्करस्य सदाकथामृतं चन्द्रशेखरगुणानुकीर्तनं नीलकण्ठगोपालसेवनं सम्भवन्तु मम जन्मजन्मनि स्वामिन् सर्वं जगन्नाथ यावत् पूजावसानकं तावत् प्रीतभावेन लिङ्गेऽस्मिन् सन्निधिं कुरु आवाहितो भव स्थापितो भव सुमुखो भव सन्निहितो भव सन्निहितो भव मुकुन्दितो भव प्रसीद सत्यो जातमर्पद्यामि भगवान् शङ्करस्वामिने नमः आवाहनं समर्पयामि सत्यो जाताय वै नमो नमः भगवान् शङ्करस्वामिने नमः रत्नसिंहासनं समर्पयामि ओं भवे भवेन भगवान् शङ्करस्वामिने नमः आद्योः पाद्यं समर्पयामि भवे अति भवे भवस्व मां भगवान् शङ्करस्वामिने नमः अर्घ्यं समर्पयामि भवोद्भवाय नमः भगवान् शङ्करस्वामिने नमः आचमनीयं समर्पयामि ओं अथ स्नानं वामदेवाय नमः भगवान् शङ्करस्वामिने नमः स्नानं ओं याः फलिनीर्याफलापुष्पायाश्च पुष्पिनीः बृहस्पतिप्रसूतास्तानो युञ्जन् स्वगंहसः తేడా అనిపిస్తుంది అని చూస్తున్నా లాస్ట్ కూడా ఉంటుంది కదా అంతా మోసం సార్ అంతా మోసం ఏమన్నా కానీ ఇప్పుడు ఇవి ఫ్రెష్ కాయలు కాదు ఇవి ఎప్పుడవో అమ్మేస్తారు
అది కొబ్బరి బొండాలాగా వచ్చి మిగిలిపోయి ఎండిపోయి కాయ కూడా వస్తుంది. ఇందులో పోతాయి. దేవుడికి వామదేవాయ నమో, జ్యేష్ఠాయ నమో, శ్రేష్ఠాయ నమో, రుద్రాయ నమో, కాలాయ నమో, వక్రవికరణాయ నమో, బలవికరణాయ నమో, బలాయ నమో, బలప్రమథనాయ నమో, వస్త్రభూతమనాయ నమో, మనోన్మనాయ నమః. జ్యేష్ఠాయ నమః ఇది వస్త్రమహోర్పయామి, శ్రేష్ఠాయ నమః చతుర్విధమహోర్పయామి, కాలాయ నమః ఇది గంధం సమర్పయామి, ఫలవికరణాయ నమః ధవలాక్షతాన్ సమర్పయామి, బలవికరణాయ నమః బిల్వదలం సమర్పయామి, బలాయ నమః ధూపమాగ్రాపయామి, బలప్రమథనాయ నమః దీపం దర్శయామి, సర్వభూతమనాయ నమః నైవేద్యం. భూర్భువస్సువః సవితృవరేణ్యమర్గో దేవస్య ధీమహి యోజనః ప్రచోదయాత్ సత్యం ధృత్వేన పరిసించామృతమస్తు మృతోపస్తరణమసే. భగవాన్ శంకరస్వామినే నమః. నారికేళశకలాన్ని నివేదయామి. ఓం ప్రాణాయ స్వాహా, వాణాయ స్వాహా, యానాయ స్వాహా, మధ్యే పాణి సమర్పయామి. ఉత్తరాభోహస్తో వృక్షాలయ వాదో వృక్షాలయ దాశమం సమర్పయామి. మనోన్మనాయ నమః. తాంబూలం తాంబూలం సమర్పయామి. అఘోరేభ్యేతి మంగళనీరాజనం దర్శయామి. మంగళనీరాజనం దర్శయామి. ఓం అఘోరేభ్యో అఘోరేభ్యో ఘోరఘోరేభ్యः సర్వేభ్యः సర్వేభ్యः నమస్తే అస్తు. రుద్రరూపేభ్యः ఉత్తరనీరాజనం సమర్పయామి. తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్రః ప్రచోదయాత్. వివిధూర్ణమంత్రపుష్పం సమర్పయామి. ఈశానస్త్రవిద్యానామీశ్వరస్త్రభూతానాం బ్రహ్మాధిపతిర్బ్రహ్మణోధిపతిర్బ్రహ్మా శివో మే అస్తు సదా శివోం. ఆత్మప్రదక్షిణ నమస్కారాన్ సమర్పయామి. ఆత్మప్రదక్షిణ నమస్కారాన్ సమర్పయామి. ఓం భవాయ దేవాయ నమః, ధ్రువాయ దేవాయ నమః, ఈశానాయ దేవాయ నమః, సుమతే దేవాయ నమః, రుద్రాయ దేవాయ నమః, ఉగ్రాయ దేవాయ నమః, భీమాయ దేవాయ నమః, మహతో దేవాయ నమః. భవస్య దేవస్థపత్న్యై నమః. ఓం సర్వస్య దేవస్థపత్న్యై నమః. ఈశానస్య దేవస్థపత్న్యై నమః, సుమతే దేవస్థపత్న్యై నమః, రుద్రస్య దేవస్థపత్న్యై నమః, ఉగ్రస్య దేవస్థ మహతో దేవస్థపత్న్యై నమః. నీళ్ళు తీసుకొని ఈ తర్పణం దాకా వదిలిపెట్టండి. సన్నగా తారగండి. ఓం దేవం దర్పయామి, సర్వం దేవం దర్పయామి, ఈశానం దేవం దర్పయామి, వసుదేవం దర్పయామి, రుద్రం దేవం దర్పయామి, ఉగ్రం దేవం దర్పయామి, భీమం దేవం దర్పయామి, మహాంతం దేవం దర్పయామి, భవస్య దేవస్థపత్న్యం దర్పయామి, సర్వస్య దేవస్థపత్న్యం దర్పయామి, ఈశానస్య దేవస్థపత్న్యం దర్పయామి, విశ్వదే దేవస్థపత్న్యం దర్పయామి, రుద్రస్య దేవస్థపత్న్యం దర్పయామి, ఉగ్రస్య దేవస్థపత్న్యం దర్పయామి, భీమస్య దేవస్థపత్న్యం దర్పయామి, మహతో దేవస్థపత్న్యం దర్పయామి. యథాస్యోఘోర ధనుర్పతిష్ఠతే. ఓం అఘోరేభ్యో ఘోరేభ్యో ఘోరేభ్యः సర్వేభ్యः సర్వేభ్యः నమస్తే అస్తు. రుద్రరూపేభ్యः తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్రః ప్రచోదయాత్. ఓం నమః శివాయ జపం చేయండి 11 సార్లు. తత్పురుషాయ విద్మహే మహాదేవాయ తత్పురుషాయ విద్మహే మహాదేవాయ తన్నో రుద్రః ప్రచోదయాత్. తత్పురుషాయ విద్మహే మహాదేవాయ తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్రః ప్రచోదయాత్. రుద్రగాయత్రీ పేన భగవాన్ సర్వాత్మ భగవాన్ శంకరస్వామి దేవతాస్ ప్రియతాస్ ప్రసన్న వరదా భవతు. ఓం ఆశాస్తే సంవిధమానోసౌ ఆయురాశాస్తే సుప్రజాస్వమాశాస్తే సజాతవనస్యామాశాస్తే ఉత్తరాం దేవయజ్యామాశాస్తే భూయో విస్కరణమాశాస్తే దివ్యం ధామాశాస్తే విశ్వం ప్రియమాశాస్తే యదనేన విశాశాస్తే తతశ్చాతద్రుద్యాత్ తతస్మే దేవారాసం తాం తదగ్నిర్దేవో దేవేభ్యో వనతే యజమగ్నేర్మానశాః ఇష్టం చ వీతం చ ఉభే చ నోద్యా వా పృథివీ అగుంహతస్పాదాం హేగతిర్వామశ్చేదం చ నమో దేవేభ్యः. భగవాన్ శంకరస్వామినే నమః. నిర్మాల్యం విసృజ్య ఉత్తరసండీశ్వరాయ నమః. నిర్మాల్యం విసృజ్య పంచామృతస్నానం. ఓం ఆప్యాయస్వ సమేధతే విశ్వతస్వ మౌరుష్ణిజం భవావాజస్య సంగతే. శంకరస్వామినే నమః. దదిక్రావర్ణో అకారశం విష్ణోరస్తస్య వాజినః
सुरभिनो मुखाकरदुप्रण आयुंसे तारिषतो प्रतिग्रावर्णाकारं विष्णोरस्पस्य वाजिनः सुरभिनो मुखाकरदुप्रण आयुंसि तारिषतो शुक्रमसीद्योतिरसि तेजोसि देवो वत्सवितोत्पुनां तच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः मधुवातार्तायते मधुक्षरं दिसिन्धवः आद्वेर्णस्तन्द्वौषधेः मधुनक्तमुतोहसमधुमत्पार्थिवगौरजः मधुद्योरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुमस्तु सूर्यः आद्वेर्गावो भवन्तु नः ఆద్వేర్గావో భవంతు నః చిరుకుల సమయం ఇది చక్కరే అనుకున్నాం దాంతో వచ్చింది ఇది ఆద్వేర్గావో భవంతు నః సాధుపవస్వ దివ్యాయ జన్మనే సాధరింద్రాయ వేదనామనే సాధమిత్రాయ వరుణాయ వాయవే బృహస్పతయే ఉత్తమాగుమదాభ్యః కొంచెం కొంచెం ఏంటి పొద్దున ఉంటే కావాలి యాః ఫలినేర్యా ఫలా పుష్పాయాశ్చ పుష్పిణీః బృహస్పతి ప్రసూతాస్తానో చంద్రగం సహ స్థానోంచంతగం హసః భవాన్ శంకర స్వామినే నమః పంచామృత స్నానానంతరం ఫలోదక స్నానం సమర్పయామి ఓం अस्य स्त्रियर्द्रस्तमष्टस्यानुष्ठप्छन्दः अघोर ऋषिः शङ्करणस्तरूपो योऽसावादित्यः अग्निक्रतुजरमायामिष्टकायागं रुद्राभिषेके विनियोगः सकलस्तरुद्राध्यायस्य रुद्रो देवता एका गायत्रीच्छन्दः तिस्रोऽनुष्टुभः तिस्रहन्तयः सप्तानुष्टुभः ये जगत्यौ अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः ऋतपूर्णमाहात्मने तर्जनीभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः विरोढबन्धात्मने अनामिकाभ्यां नमः ज्योतिष्ठोमात्मने अनिष्टिकाभ्यां नमः रकृत्वात्मने करतलकरपृष्ठाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः ऋतपूर्णमाहात्मने शिरहे स्वाहा चातुर्मास्यात्मने शिखायै वसटो विरोढबन्धात्मने कवचायुहं ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषटो सर्वकृत्वात्मने अस्त्राय होटो भूर्भुवस्सुवरोमदिग्बन्धः ध्यानम् आपातालनमस्तलान्तभुवनब्रह्माण्डमाविस्फुरज्योतिस्फाटिकलिङ्गमौलि बृहत्पूर्णेन्द्रवान्तामृतेः अस्तोकापृतलोकमेशमनिसमृद्रानवाकान्यबन्ध्यायन्नीप्सितसिद्धये प्रतिपदं विप्रोपिसिञ्चेश्चिवं ब्रह्माण्डव्याप्तदेहाभिहितेः पावमानाभुजङ्गेः कण्ठे कालाः कवर्ताकलाश्चण्डकोदण्डहस्ताः रक्षार्द्राक्षभूषा प्रणतभयहराः साम्भवामूर्ति भेदाः रुद्रा श्रीरुद्रसूक्तप्रकटिता विभवान प्रियश्चन्तु सौख्यम् ॐ सञ्च मे मयश्च मे प्रियञ्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे सच्च मे भगश्च मे द्रविणं च मे जन्ता च मे दर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविश्च मे यात्रञ्च मे सौश्च मे वृथुश्च मे क्षीरञ्च मे लेश्च मे अर्धञ्च मे अमृतञ्च मे लक्ष्मञ्च मे रामयश्च मे जीवादुश्च मे दीर्घायुत्वञ्च मे नमित्रं च मे भयञ्च मे सुखञ्च मे शयनञ्च मे शूषा च मे सुदिनञ्च मे ऊर्क्ष मे ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवभूतो देशवे नमः नमस्ते स्तुधन्वने बाहुभ्यामुदते नमः जातयशुस्तिवतमा शिवं बभूपते तनः शिवासरव्यायातवतया नो रुद्रमुडज याते रुद्रशिवातनोरघोरा पापकाशिने तया नस्तनभाषं तमजाग्रिसन्तापि चाकसेः यामिषं गिरिसन्तहस्ते बिभर्स्यस्तवे शिवाङ्गिरित्रतां कुरुमाहिकं सेः पुरुषं जगतो शिवेन वचसा त्वा गिरिसाच्छावदामसे यथा नस्त्रभमिज्जगदयक्ष्मकं सुमना असतो अध्यवोचदति भक्ताः प्रथमो दैव्योऽभिषको अहीगुस्तु सर्वाण्यं भजन् सर्वाश्च जातधान्यः असौ यस्ताम्रोरुणमुदपुरुस्तु मङ्गलः ये क्षेमाकं रुद्राभितो दिक्षुस्त्रिताः सहस्रसो वैशाखं हेडईमहे असव्योपसर्पधनीलग्रीवो विलोहितः तेनं गोपादृशन्नदृशन्नतः अर्यः तेनं विश्वाभूतानसदृष्टोमणयातिनः नमो अस्तु नीलग्रीवादिसहस्राक्षाय मीडुषे अथ वजयस्तहत्वा नो हन्देभ्यो करं नमः
प्रमञ्च धन्वनस्त्वं भजोरार्त्नयोर्जां यास्तते हस्ते शवः पराता भगवोपा अवदत्यधनश्चुकं सहस्राक्षसते सते निशीर्यशल्यानां मुखासपोनस्तु मना भव विद्यं दनः कवर्तिनविसर्जपानवागुम्मुता अनेसन्नस्ये सव आभुरस्य निसङ्गतिः याते हेतिरमेडष्टमहस्ते बभूवते धनः ययास्मान् विश्वदस्तमयक्ष्मजावरिभ्वजां नमस्ते अस्त्वायुधायानाथताय कृष्णवे वाभ्यामुदते नमो बाहुभ्यां तव धन्वने मृते धन्वनो हेतिरस्मानुनक्तु विश्वतः अधो यहिस्तवारयस्मन्निदेहितं नमस्ते अस्तु भगवन्न विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवेदेनान्येति साञ्जपते नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमस्तिस्पिञ्जराय दत्तसीमते पथीनां पतये नमो नमो बब्लुहाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तदावने क्षेत्राणां पतये नमो नमस्तूतायाहं च यवनानां पतये नमो नमः लोहितायस्तुपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वानिजाय कक्षाणां पतये नमो नमो भुवन्त्यदेवानमस्कृताय वसतीनां पतये नमो नमो उच्चैर्गोधाय क्रम्दे देवत्तीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः नमस्तहमानाय व्याधिनीनां पतये नमो नमः ककुवाय सिंगिने स्तेनानां पतये नमो नमो सिंगिनः हिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायोनां पतये नमो नमो चेरवे वृचरा यारण्यानां पतये नमो नमस्त्रुकाभिभ्यो जिघाकुंसद्भ्यो विष्णुदामतये नमो नमो समद्भ्यो नक्तञ्जरद्भ्यः प्रकुरन्तानां पतये नमो नमः विष्णीशने गिरिशराय कुलुञ्चानां पतये नमो नमः यशमद्भ्यो धन्वाभिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रति दधानेभ्यश्च वो नमो नमः आयश्चद्भ्यो विसृजद्भ्यश्च वो नमो नमो सिद्भ्यो विद्युद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमस्त्वपद्भ्यो जागृद्भ्यश्च वो नमो नमश्चिष्टद्भ्यो दावद्भ्यश्च वो नमो नमस्त्वाभ्यस्त्वावदिभ्यश्च वो नमो नमोस्त्वेभ्यो अश्वपदिभ्यश्च वो नमः नमः व्याधिनेभ्यो विविध्यं देभ्यश्च वो नमो नमः मुगनाभ्यस्तृकुमतेभ्यश्च वो नमो नमः कृष्टेभ्यः कृष्टपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महद्भ्यः शुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमस्तेनाभ्यश्च वो नमो नमः शत्रुभ्यस्सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षद्भ्यो रगारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः ईशोकरद्भ्यो धन्वाकरद्भ्यश्च वो नमो नमः मृगजभ्यस्तुनिभ्यश्च वो नमो नमः स्वेभ्यस्तपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमश्चर्वाय च वसुपतये च नमो नीलग्रीवाय च शतिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमः गिरिशाय च त्रिपिष्ठाय च नमः मेरुष्टमाय चेषुमते च नमः ह्रस्वाय च वामनाय च नमः बृहते च वृषीयहे च नमः रुद्धाय च समृध्वने च नमो क्रियाय च प्रथमाय च नमासवे च आजराय नमः शीघ्रियाय च सीभ्याय च नमः ऊर्म्याय च वस्तुन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय नमो जघन्याय च बुध्नियाय नमः स्तोभ्याय च प्रतिसर्याय नमो याम्याय च क्षेम्याय च नमो रुवर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय नमो वन्याय च कक्षाय नमः स्रवाय च प्रतिस्रवाय च नमः सुसेनाय च सुरथाय नमः स्तूराय च हुन्दते च नमः वर्मिने च मरोधिने च नमः बिल्मिने च कवचने नमः श्रुताय च कृतसेनाय च नमो दुभ्याय च हनन्याय नमो दृष्णवे च प्रमृषाय नमो दूताय च प्रहिताय नमो संगिने च दिमते नमस्ते क्षिणे सवे च युजने च नमस्वायुधाय च सधन्वने च पस्तृप्त्याय च पत्याय नमः काट्याय च नीप्याय नमः स्तूत्याय च सरस्याय नमो नाद्याय च मे सन्ताय च नमः कूत्याय च वट्याय नमः वर्ष्याय च वर्ष्याय नमः मेघ्याय च विद्युत्याय नमः इन्द्रियाय च तप्याय नमः वात्याय च रेश्मीयाय नमः वास्तव्याय च वास्तुपाय च हरों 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 हर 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 नमः सोमाय च रुद्राय नमस्ताम्राय च अरुणाय च नमस्तेषाय च वसुपतये नमः उग्राय च भीमाय नमो देवधाय च दूरदेवधाय च नमो हन्त्रे च हनीयहे च नमो वृक्षेभ्यो हरिकेशे नमस्ताराय नमस्सम्भवे च भवे नमस्शङ्कराय च वयस्कराय नमः शिवाय च शिवतराय च नमः शिवाय च शिवतराय च नमस्तीर्ध्याय च कोल्याय नमोक्तार्याय च वार्याय च नमः प्रतरनाय च उत्तरनाय नमः तार्याय च आलाद्याय च नमस्तस्याय च भेन्याय नमः कप्त्याय च वाक्याय च नमैरन्याय च प्रबुद्ध्याय नमः क्षराय च क्षयनाय च नमः कपर्दिने च वलस्थये च नमः गोष्ट्याय च रुक्ष्याय नमः स्तूत्याय च गेह्याय नमः काट्याय च कक्वरेष्ठाय नमो हृदयाय च
वेस्प्याय नमः पाकुं सव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय नमो लोप्याय च औलप्याय च ऊर्व्याय च सौर्याय नमः पर्ण्याय च अर्णहत्याय नमः उपकर्माणाय च विघ्नते च नमाख्यदते च प्रक्षिदते सर्वावक्किरिकेभ्यः देवानां हृदयेभ्यो नमः वक्षीनकेभ्यो नमः वज्रवत्केभ्यो नमः अनर्हतेभ्यो नमः आमेवत्केभ्यः द्रापेयं ददस्पदे दरिद्रं नीललोहिता येषां पुरुषाणां येषां पशूनां मा भैर्मारोम येषां किञ्चनाममुदो यातेर्द्रहिवादनो शिवा विश्वाहपेशजे वार्द्रस्य वेहदीतया नमन जीवसे इमाकुमर्द्रायोपसेकवर्तिने क्षेद्वीराय प्रभरामहे वचं यथानस्तमसद्दिवदरिष्पदयुष्टं पुष्टं ग्रामे अस्मिन्नादुरं पुराणोर्द्रोदनो मे स्कृतिक्षेद्वीराय नमसा विधेमते यश्चन्द्रयोस्तमरायते पिता तदस्यामतो रुद्रप्रणीतौ मानमहान्द्रधमानोद्भकं मानोक्षन्त मतमानमक्षितं मानावधे पितरं माता मानम्रियामानस्तनवोर्द्रदेरिसः मानस्तकः यमानायुष्मानगोष्मानस्वेशरीरः वीरान्मानोर्द्रभामितोवधेरवस्पं तोर्मसा विधेमते आरात्ते गोघ्नवतपूर्धग्ने क्षेद्वीराय सुमनमस्मेते अस्तु रक्षासनो दशिदेव प्रोक्ष्यधासनश्रमयच्छद्वरः स्तुहे स्तुतं गर्तहदमुजवानमृगन्न भीम उपहत्रमुग्रं मुणाचरित्रेण द्रस्तवानोन्यन्ते स्नेहं दिशेनाः वरुणोर्द्रस्य हे द्रोणत्वृत्वेतस्य दुर्मदरघायोः अवस्थिरां भवद्यस्तुनस्तमेढवस्त्वकाय तनयानुडया मेढुस्तमसवतमसुवानस्तुमना भव रमे वृक्षाय हुणाकृत्तिमथानाश्रिविनाकं विप्रदागहे निकिरिदुलोहि ध्रमस्ते अस्तु भगवः यास्ते सहस्रं हेतयो नमस्पुनीपं तदाः सहस्रान्नहस्रदावाहवस्तव हेतयः न सामीशा नमकवः पराचे नमकाकृते सहस्रान्नहस्रहोजर्द्राधुम्यां तेषाकुं सहस्रयोजने वधन्वान् धन्मसे मूर्त्रे अस्मिन् महत्यन्नमेयन्तरिक्षभवाधे नीलग्रीवादिकण्ठाः सर्वाधाक्षमाधराः नीलग्रीवादिकण्ठाद्वकमुद्रापस्थिताः ये वृक्षेहदश्चिञ्जरैलग्रीवविलोहिताः ये भूतानामधिपतयो शिखासक्कवर्तिनः ये अन्ये सयुध्यं दिवात्रे हतवदनानो ये बधामधिरक्षज ऐलवृधा यव्यतः ये दीर्घान् प्रतरन्तु शुकावन्तोऽनुसिंगिनः एतावन्तश्च भूजाकुंसश्चिधोर्द्रावतस्थिरे येषाकुं सहस्रयोजने वधन्वान् धर्मसे नमोर्द्रेभ्यो ये पृथिव्यामेयं विजेशामन्नं वातो वर्षमिसवस्तेभ्यो सप्राजेरः दक्षिणां सप्रतीजेरहोदीचेरहोर्द्वास्तेभ्यो नमस्ते न वृजन्तु तेजं निष्पायश्च न द्वेष्टं भो गम्भे दधामि त्र्यम्बकं विदामहे गन्धं मुष्टिवर्धनं प्रवारकमे वन्दनानुच्चोरुक्षमावृताद रुद्रोग्नो यक्षुहोदिशोर्द्रविश्वभुवनावेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमे सम्प्रायः मृत्युमर्त्याय हन्तवे तान् यज्ञश्च माय सर्वानवेजामहे मृत्यवे स्वाहा प्राणानां गन्धिरशरुद्रोमाविधान्तकः येनान्येनाप्यादि स्वां नमो रुद्राय विष्णवे मृत्युर्मे बाहे ॐ शान्तिः ॐ अग्ना विष्णो सजोषसेमा वर्तन्तु माङ्ग्रः जुम्नैर्वाजे विरागतं वाजश्च मे प्रथमश्च मे प्रेतिश्च मे प्रतिश्च मे दैतिश्च मे कर्तुश्च मे धुरश्च मे नृकश्च मे रावश्च मे श्रुतिश्च मे ज्योतिश्च मे धवश्च मे प्राणश्च मे बाणः च मे व्यानश्च मे सुश्च मे दित्तञ्च मे आदितञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मवजश्च मे दहश्च मायुश्च मे धरातम आत्मा च मे तनोश्च मे धर्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे वरोगंसि च मे शरीराणि च मे ज्येष्ठञ्च मे आदिवत्यञ्च मे मन्युश्च मे वामश्च मे मश्च मे अम्भश्च मे जयमा च मे महिमा च मे अधिमा च मे प्रतिमा च मे रुष्मा च मे राघोजा च मे वृद्धञ्च मे वृद्धिश्च मे सत्यञ्च मे श्रद्धा च मे अधिकश्च मे धनञ्च मे सश्च मे दशिश्च मे क्रीडा च मे वदश्च मे दानञ्च मे दृष्टमानञ्च मे सूक्तञ्च मे सुकृतञ्च मे पितञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यश्च मे दुगञ्च मे सुपदञ्च मे अर्धञ्च मर्तिश्च मे क्लुप्तञ्च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे सञ्च मे मयश्च मे व्रजञ्च मे कामश्च मे सोमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे हश्च मे भगश्च मे रविनञ्च मे यमताज मे दत्ताज मे क्षमश्च मे दुर्दश्च मे श्वञ्च मे महश्च मे सम्यश्च मे यात्रञ्च मे सूश्च मे वृथोश्च मे धीरञ्च मे लयश्च मे अर्थञ्च मे अमृतञ्च मे लक्ष्मञ्च मे नामयश्च मे देवादश्च मे दीर्घात्वञ्च मे मित्रञ्च मे भयञ्च मे दिगञ्च मे सेनञ्च मे सुषा च मे सुदिनञ्च मे ऊर्च मे सुहृता च मे वजश्च मे रसश्च मे कृतञ्च मे मधु च मे सिद्धिश्च मे दिवेदिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रञ्च मे उद्भित्यञ्च मे रेयश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे भुज मे भ्रुच मे भुज मे भुजश्च मे पूर्णञ्च मे पूर्णधरञ्च मे क्षितिश्च मे भुजवाश्च मे अन्नञ्च मे क्षुश्च मे बृहदश्च मे दवाश्च मे मासाश्च मे द्राश्च मे गाश्च मे खल्वाश्च मे गोधूमाश्च मे मुसुराश्च मे प्रियङ्गवश्च मे नवश्च मे समाकाश्च मे निवाराश्च मे स्माच मे वृत्तिकाच मे क्रयश्च मे विरोधाश्च मे कदाश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे सीसञ्च मे द्रवश्च मे धामञ्च मे लोहञ्च मे अग्निश्च मापश्च मे विरुधश्च मे महोदयश्च मे कृष्णपत्यञ्च मे कृष्णपत्यञ्च मे राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुश्च मे हतिश्च मे कर्मच मे शक्तिश्च मे अर्धश्च मे यमश्च पतिश्च मे गतिश्च मे अग्निश्च मे इन्द्रश्च मे सोमश्च इन्द्रश्च मे सविताः इन्द्रश्च मे सरस्वती इन्द्रश्च मे पूषा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे मित्रश्च इन्द्रश्च मे वर्णश्च इन्द्रश्च मे तुष्टाः इन्द्रश्च मे धाता च इन्द्रश्च मे विष्णुश्च इन्द्रश्च मे अश्विनौ च इन्द्रश्च मे वृद्धश्च इन्द्रश्च मे श्वेत मे देवा इन्द्रश्च मे पृथिवी च इन्द्रश्च मे अन्तरिक्षं च इन्द्रश्च मे द्यौश्च इन्द्रश्च मे दशश्च इन्द्रश्च मे मूर्धा च मे इन्द्रश्च मे प्रजापतिश्च इन्द्रश्च मे गुंसश्च मे रश्मिश्च मे दाप्यश्च मे अधिपतिश्च मे वागुंसश्च मे अन्तर्जामश्च मे इन्द्रवाजवश्च मे त्रावणश्च मे अश्विनश्च मे ऋतुप्रस्थानश्च मे शुक्रश्च मे धीतमा ग्रहणश्च मे विष्णुदेवश्च मे
ध्रुवश्च मे वैश्वानरश्च मधुग्रहाश्च मेदिग्राह्याश्च मे द्राग्रश्च मे वैश्वदेवश्च मे मरुत्वतेजाश्च मे महेन्द्रश्च मादित्यश्च मे सावित्रश्च मे सारस्वतश्च मे वौष्णश्च मे वात्मीवतश्च मे हारेयो जनश्च मे विध्वश्च मे बर्हिश्च मे वेदिश्च मे वृष्णयाश्च मे ग्रावानश्च मे स्वरवश्च मे परवाश्च मे देशमने च मे विद्वानकलहश्च मे वायव्यानि च मे पुतपृष्ठमाधुनेश्च मे अग्नेद्रञ्च मे अविरुद्धानञ्च मे गृहाश्च मे ततश्च मे पुरोणाशाश्च मे वचताश्च मे वृदश्च मे गाकारश्च मे अग्निश्च मे कर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवी च मे तदिश्च मे निशिश्च मे द्यौश्च मे शक्वरि रङ्गुलयोधिश्च मे यज्ञेन कल्पं तामृत्य मे स्थामच मे स्तोमश्च मे ऋतुश्च मे दीक्षा च मे तपश्च मर्दश्च मर्धं च मे रात्रयोरुष्ट्या बृहद्रथं धरे च मे यज्ञेन कल्पेतां गर्भाश्च मे वस्ताश्च मे त्रेविश्च मे त्रेवी च मे दत्यवाट्च मे दत्योही च मे पञ्चाविश्च मे पञ्चावी च मे रवस्तश्च मे रवस्था च मे त्रिजवाट्च मे त्रिजौही च मे पष्टवाश्च मे पष्टौही च मे वृक्षा च मे वशा च मे वेहश्च मे ऋड्वाञ्च मे धेनुश्च मे आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां पानो यज्ञेन कल्पतां ज्ञानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां कुस्त्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एकाच मे दुस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतुस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे हत्रिंशश्च मे त्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे वादश्च प्रथमश्च अभिजश्च कर्तुश्च मूर्धादिविस्नियस्यान्त्यायनस्य आन्त्यश्च भुवनश्च भुवनस्याधिपतिश्च क्रीडादेवहोर्वरुज्ञनेर्हस्तदरुक्ता मदाने सिकुंशब्दिश्चे देवास्तोक्तवाद पृथिमा धर्मामाहिंसेर् मधुमनुष्ये मधुजनुष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवां शोभायै इतरोनुवदन्तु ओं शान्तिः మామూలు అభిషేకం చిన్నగా వాటర్ చేస్తుండండి ఉద్దరంతో చేస్తున్నాను చిన్నగా ఓం దశ్చం ఒక 10 నిమిషాలు ఓం దశ్చం దేవరావరణీమహే గాతం యజ్ఞాయ గాతం యజ్ఞముదే దేవే ఏ స్వస్తిరస్తునః స్వస్తిర్మానసేభ్యः ఊర్ధ్వంజగాతభేషజం సన్నోస్తు ద్విపదే సంచస్పదే వంశాం దిశాంతిः ఓం సహస్రహీరసావృతసహస్రావాసభోగం విశ్వతా వృత్వా అత్యధిష్టద్దిశాంకులం ప్రసేవేదం సర్వం యద్భూతమిశ్చభవిజం తథామృతత్వశ్చేషానः ఇదన్నేనాతిరోహతి ఏతావానస్య మహిమా అతో అధ్యాయాకుశ్చపూరుషः వాదోऽस्य విశ్వాభూతాని త్రిపాదస్యామృతం దివేర్వాదోర్ధోదే పురుషः వాదోऽస్య పునః తతో విశృంగక్రామतो శాసనానశనేవి తస్మాం విరాడజాయత विराजोऽधिपूरुषः जातोऽत्यरिष्टतपश्चात् भूमिमुधो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता सन्दोऽस्य सीदात्यं ग्रेस्मै ध्वंसरद्दवैः सप्तास्यासन्न परिधयः त्रिसप्तसमिधः कृताः देवा यज्ञं तन्वानाः बध्नन् पुरुषं दशमतं यज्ञं बर्हि प्रोक्षन् पुरुषं जातमकृतः तेन देवायुधं तथाध्या हृदयश्चेतस्मान् जिज्ञास्तर्वहतः समृतं रसराज्यं रजोश्चागुश्चक्रे वायव्यानो आरण्यान् ग्राम्याश्च ये तस्मां जिज्ञास्तर्वहतः तस्तामान् जिज्ञिरे छन्दागुं सीज्ञिरे तस्मादयायत तस्मादस्वाजायन्त एके च वजाततः गावो हयज्ञिरे तस्मादस्माज्जाताय दावजः यत्पुरुषं यददुः यथा विकल्पयन् भङ्गिमस्य को बाहो गावोरुबाधा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुरायण्यकृतः पूर्वोदयस्य द्वैश्च व्यागं सूत्रो जायत चन्द्रमामनसव जातः चक्षुस्तूर्यो जायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्योऽस्मवर्तत अभ्यां भूमृहस्त्रोत्रादधा लोकाग्मकल्पयन् वेदाहमेतमृतं महान्तमादित्यवर्णमस्तु वारे सर्वाणि रूपाणि हित्यधीरः नामानि कृत्वा अभिवन्दितास्ते दातापुरस्ताद्यमुदा जहाराजकृप्रविद्वान् सहस्रः तमेवं विद्वान् वर्तहे भोजनान्यप्पं धाजनाय विद्यते यज्ञेन यज्ञमेन देवास्तान् धर्मान् प्रथमान्यासन् देहनागमहिमानः प्रपूर्वे साध्यास्तन्ति देवाः अभ्यस्तम्भोति पृथिवीरसाश्च विश्वकर्मणस्तमवर्तदाधे तस्त्वष्टाविधद्रोहमे तत्पुरुषस्य समाधानमग्रे वेदाहमेतमृतं महान्तम् आदित्यवर्णमनपरस्तात् तमेवं विद्वान् वर्तहे भोजनान्यप्पं विद्यते जनाय प्रजावलिस्य दिगर्भयं तः जायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनं मरीचेनामनमिश्चन्ति वेदसः यो देवेभ्यः आतपते यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रचाय ब्राह्मणे कृतं ब्राह्मञ्जनयन्तः देवाग्रे तत्ब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा सन्वसे प्रीष्यते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ जातम् इष्टं मनिशान अमं मनिशान सर्वं मनिशान ओं शान्तिः हिरण्यवर्णां हरणीं सुवर्ण रजतस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामस्त्वं पुरुषानहम् अश्वपूर्वामृतमद्यामस्तिनादप्रबोधिनीं श्रियं देवीं होप्यदेशीर्मा देवी दहतां तां सोऽस्मि तां हिरण्यप्राकारामार्द्रां ज्वलन्तीं
तृप्तां दर्पयन्ते पद्मेशितामुद्मवर्णां तामिह वक्पये श्रियं चन्द्रां प्रभाहां सातुलं दिव्यं लोके देवदुष्टावतारां तामक्मिनीमें शरणमहमृपद्य लक्ष्मीर्मे नश्चतां तामृणे आदित्यवर्णे तपसोति जातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपथानुदन्तमाजान्तराजाश्च वाक्या लक्ष्मीः वै तमां देवकीर्तिश्चनाथः आदिर्भूतोऽस्मिराश्चेऽस्मिन् कीर्तिमूर्तिं ददाति मे कृत्विभासावलां ज्येष्ठां लक्ष्मीर्नाथयाम्यहम् अभूतिमथमूर्तिञ्च सर्वान्नमे गृहात् अन्धत्वारां दुराधन्तमुष्टां गृहिणीम् ईश्वरीमुरभूतानां तामिह वक्पये श्रियं श्रीर्मे भेद लक्ष्मीर्मे नश्चत मनसक्काममाकोदं वादसत्यमसीमः शोनागमरोहमन्नस्य स्त्री स्त्रीतामितः कर्तमेन प्रजाभूतामय सम्भवकर्तमां श्रीं नासे मे कुले मातरमत्वमालिनीम् आपश्च्यन्ति निग्धानि क्लितोऽथ मे गृहे च देवीं मातरं श्रीं नासे मे कुले आर्द्रां मुष्करणीं मुष्टिमङ्गलां मत्वमालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेद ममावह आर्द्रां निःकरणीं निष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेद ममावह ताम् आवह जातवेद लक्ष्मीमनवगामिनीं यस्यां हिरण्यमृभूतं गावो दास्योस्त्वान वन्दे जम्बुरशानहं महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ शान्तिः ॐ यस्ते मन्योधद्वज्रसायकः स हवोजः पुष्यति विश्वमानसको साख्यामता समार्यन्त्वया विजासहस्कृतेन सहस्रता मन्यरिन्द्रो मन्यरेवास देवो मन्यरहोता वरुणो जातवेदाः मन्यं विष ईलते मानसेर्याः पाहिनो मन्यो नपसहजोषाः अपैः मन्यो नवसस्तवे जानवसादिजाविदहितत्रो नो अमित्रः वृत्रः तस्यः दिष्टावसमन्यावरात्तन्नः संहिमन्यो विभूत्योजासयम्भोर्भामो अभिमादिशाहः विश्वजरसनिस्तहुरिस्तः वानस्मास्त्वो जतुनोदेहि भागस्तन्नो परेदोऽस्मिन् वक्रत्वाद् विधश्च प्रजेतः नन्द्वा मन्यो कर्तव्यहेलाहं धातनोर्बलदेजाः यमेः यजन्ते अस्मिन् हुमे शर्वान्वदे चेनस्तहुरे विश्वदायः अन्यो वज्रन्हिमामावरुस्तः न आवतस्यो मृतवोऽध्यापेः अभिप्रेः दक्षिणतो भवामेधः वृत्राणि जङ्घना बभूरि सुहोमिदेरणं मध्वोग्र उपावां सुप्रथमाभिभावा प्रजा मन्यो श्रतमार्जन्तो हरिचमानसो गृहीतामरुत्वः विघ्नेशव आयुधा संसिसाना विप्रियं तुनरो अग्निरूपाः अग्निरिवमन्योदिहितस्तहस्वसेनानीर्नस्तहुरे भूतयेति अत्वालिहत्रो नभजस्त्ववेदवो जोमिमानो मृदोऽनुतस्वां सहस्रमन्योहिमातमस्मरजन्मृन्मुन्नन्वेहितत्रो न विरं देवाज अनुवारुद्रवसीवसन्न यसेकजत्वम् एको बहुनाशमन्यविलितविषं संयुधये संससादे अकृत्तरत्वया जावयं नमन्तं भवशं विजयाय कर्मः येषकृतेन्द्रयवानवप्रभो अस्माकं मन्योजिपापवेह प्रियन्ते नाम सहरे गणेमसि विद्मातमुच्छं यत आबभूता आभूत्या सहजावद्रसाय गतः वरस्ते भूत उत्तरं कृत्वा नो मन्यो सहमेत्येति महाधनस्य बृहूत संसृजे संदृष्टं धनमुभयं समाकृतमस्मभ्यं दत्तां वर्णश्च मन्यः यं दधानाहुरेशत्रवपराजितासः अपजनयन्तां धन्वनागा धन्वनाजिञ्जयेम धन्वनातीव्रास्तमनो जयेम धनुश्चत्रोर्वकामं पुनोदे धन्वना सर्वा प्रतिशो जयेम शान्ता पृथिवी सर्वं देवृणो देव्यभयन्नोऽस्तु शिवातिशा पृथ्वीशा उद्विशो न आपो विश्वतः परिपान्तो श्रोतिशान्तिः जातवेदसे सनवामसोमरातीयत निदः दिवेदः तनः परशुतु दुर्गान् विश्वानावेव सिन्धुं नृताच्चग्निः तामग्निवर्णां तपसाद्दुलन्ते वैरोचनीं कर्म बलेह दुष्टां दुर्गां देवीं शरणमहमृपद्य हितरसे नमः अग्ने त्वं वारजानव्योऽस्मान् दुस्तिभिरति दुर्गान् विश्वा पूश्च उर्वे बहुलान उर्वे भवातोकाय तनयाय संयोः विश्वानिनो दुर्गः जातवेदस्मिन्ननावादृतादिपरिसे अग्ने त्रिवन्मनसा गुणानोऽस्माकं नोध्यपिता अनूनां कृतनाचितकं दहमान उग्रमग्निं हवेम रमास्ततस्तादो शनः परशुतु दुर्गान् विश्वाक्षामग्देवोऽधितरताच्चग्निः तत्नोत्कमेभ्यो द्वरेह जनाच्चहो दानव्यस्तदस्ये साञ्चाग्ने धर्मं विप्रयस्वास्त्वप्स्यं च सौभगमायजस्वा गोभिर्दुष्टमयितमसिक्तमतवेन्द्रविष्णोन् नागस्य पृष्ठं सम्मधानो वैष्णवीं लोक इहमादयं तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् ॐ शान्तिः ॐ भद्रं कर्णे विष्णुयामदेवाः भद्रं दस्येमाक्षप्रियत्राः श्रीरङ्गये स्तुष्टुवागंसस्तनोभिः यसेम देवहि तमदायः स्वस्ति न इन्द्रो वृत्तस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः नमो ब्रह्मणे नमो स्वप्नये नमो पृथिव्यै नमो सुदीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ शान्तिः सहना भवतो दहनो भुनक्तो सह वीर्यं ग्रवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः सहना भवतो सहनो भुनक्तो सह वीर्यं ग्रवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः भगवान् शङ्करस्वामिने नमः रुद्राभिषेकवस्तु सुवर्णाभिषेकवस्तु अनकाभिषेकोऽस्तु
त्रितलं त्रिगुणाकारं त्रिनेत्रं चतुर्यायुधं त्रिजन्मपापसंहारं एकबिल्वं शिवार्पणं त्रिशाखै बिल्वपत्रैश्चाच्चित्रे कोमले शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् गाली एकबिल्वं शिवार्पणम् ॐ आसे क्षेत्रनिवासं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् ॐ भवाय देवाय नमः ॐ सर्वाय देवाय नमः ॐ ईशानाय देवाय नमः ॐ वसुपतेर्देवाय नमः ॐ रुद्राय देवाय नमः उग्राय देवाय नमः भीमाय देवाय नमः महतो देवाय नमः भवस्य देवस्तपत्न्यं सर्वस्य देवस्तपतिं ईशानस्य देवस्तपतिं वसुपतेर्देवस्तपतिं नमः रुद्रस्य देवस्तपतिं रुद्रस्य महतो देवस्तपत्न्यै नमः ॐ धनपतये नमः निधनपतान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः सर्वाय नमः सर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः जलाय नमः जलिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः यतस्त्वमस्तु सूर्यस्य सर्वलिङ्गगुस्थापयति पानिमन्त्रं दवित्रम् ॐ शिवाय नमः ॐ महेश्वराय नमः ॐ शम्भवे नमः ॐ विनायकने नमः ॐ चित्रशेखराय नमः ॐ वामदेवाय नमः ॐ विरूपाक्षाय नमः ॐ कपर्दिने नमः ॐ नीललोहिताय नमः ॐ शङ्कराय नमः ॐ शूलपाणये नमः ॐ गड्भाङ्गने नमः ॐ विष्णुवल्लभाय नमः ॐ श्रीविष्टाय नमः ॐ विकानाथाय नमः ॐ निकण्ठाय नमः ॐ भक्तवस्त्राय नमः ॐ भवाय नमः ॐ सर्वाय नमः ॐ त्रिलोकेशाय नमः ॐ सिद्धिकण्ठाय नमः ॐ शिवाप्रियाय नमः ॐ उग्राय नमः ॐ कपालने नमः ॐ कामारये नमः ॐ दगाधरशोधनाय नमः ॐ गंगाधराय नमः ॐ ललाटाक्षाय नमः ॐ कालकालाय नमः ॐ कृपानिधये नमः ॐ भीमाय नमः ॐ वरदहस्ताय नमः ॐ मृगपाणये नमः ॐ जटाधराय नमः ॐ कैलासवासिने नमः ॐ कवचने नमः ॐ कठोराय नमः ॐ नृप्रान्तकाय नमः ॐ मृषाङ्काय नमः ॐ वृषभारूढाय नमः भस्मोद्धूलितविग्रहाय नमः ॐ सामप्रियाय नमः ॐ सर्वमयाय नमः ॐ श्रीमूर्ते नमः मनीश्वराय नमः ॐ सर्वज्ञाय नमः ॐ परमात्मने नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ हविषे नमः ॐ यज्ञमयाय नमः ॐ सोमाय नमः ॐ पञ्चवक्त्राय नमः ॐ सदाशिवाय नमः ॐ विश्वेश्वराय नमः ॐ वीरभद्राय नमः ॐ गणनाथाय नमः ॐ प्रजापतये नमः ॐ वीरञ्जनेतसे नमः ॐ चतुर्षाय नमः ॐ गिरिशाय नमः ॐ गिरिशाय नमः ॐ नघाय नमः ॐ जङ्गभूषणाय नमः ॐ वर्गाय नमः ॐ गिरिधन्वने नमः ॐ गिरिप्रियाय नमः ॐ कृत्तिवासते नमः ॐ पुराराधये नमः ॐ भगवते नमः ॐ ब्रह्मताधिपाय नमः ॐ मृत्युञ्जयाय नमः ॐ सूक्ष्मतनवे नमः ॐ जगद्यावने नमः ॐ जगद्गुरवे नमः ॐ योगेशाय नमः ॐ महाशनजनकाय नमः ॐ चारुविक्रमाय नमः ॐ रुद्राय नमः ॐ भूतपतये नमः ॐ स्थानवे नमः ॐ हिरबुद्नियाय नमः ॐ दिगम्बराय नमः ॐ अष्टमूर्तये नमः ॐ एकात्मने नमः ॐ सात्विकाय नमः ॐ सत्यविग्रहाय नमः ॐ शाश्वताय नमः ॐ गण्डपरसवे नमः ॐ जाय नमः ॐ वासविमोचकाय नमः ॐ मुडाय नमः ॐ वसुपतये नमः ॐ देवाय नमः ॐ महादेवाय नमः ॐ अव्ययाय नमः ॐ हरये नमः ॐ भगनेत्रिपते नमः ॐ व्यक्ताय नमः ॐ नक्षात्रहराय नमः ॐ हराय नमः ॐ भूषणपते नमः ॐ व्यग्राय नमः ॐ सहस्राक्षाय नमः ॐ सहस्रपते नमः अपवर्गप्रदाय नमः ॐ अनन्ताय नमः ॐ तारकाय नमः ॐ परमेश्वराय नमः भगवानन्तरस्वामिने नमः नानाविधगुणबलवक्त्रपुष्पाक्षराणि समर्पयामि ओम प्रकृत्यै नमः ओम प्रकृत्यै नमः ओम विकृत्यै नमः विद्यायै नमः सर्वोदयप्रदायै नमः श्रद्धायै नमः विभूत्यै नमः सुरभ्यै नमः ओम परमात्मकायै नमः वाचै नमः पद्मालयाय नमः पद्माय नमः सचै नमः सहाय नमः सदाय नमः सुधाय नमः धन्याय नमः हिरण्मय्यै नमः लक्ष्म्यै नमः उच्चपुष्टायै नमः विभावर्त्यै नमः आदित्यै नमः दित्यै नमः दीप्तायै नमः वसुधाय नमः वसुधारण्यै नमः कमलाय नमः कान्ताय नमः कामाक्ष्यै नमः शिरोधम्भवाय नमः अनुग्रहवराय नमः बुद्धये नमः मनघाय नमः हरिवल्लभाय नमः अशोकाय नमः अमृताय नमः दीप्ताय नमः लोकशोकविनाशिन्यै नमः धर्मनिलयाय नमः करणाय नमः लोकमात्रे नमः पद्मप्रियाय नमः पद्महस्ते नमः पद्माक्षे नमः पद्मसुन्दरे नमः पद्मोद्भवाय नमः पद्ममुख्ये नमः पद्मनाभप्रियाय नमः रमाय नमः पद्ममालाधराय नमः देव्यै नमः पद्मन्ये नमः पद्मगन्धिन्ये नमः पुण्यगन्धाय नमः सुप्रसन्नाय नमः प्रसादाभिमुख्ये नमः प्रभाय नमः चन्द्रवदनाय नमः चन्द्राय नमः चन्द्रसहोदर्त्यै नमः चतुर्भुजाय नमः चन्द्ररूपाय नमः इन्दिराय नमः इन्द्रशीतलाय नमः
आह्लादिन्यं तुष्ट्येन शिवायं शिवकृत्यं सत्येन विबलाय नमः विश्वजनन्येन होम तुष्टयेन दारिद्र्यनाशन्येन विदिपुष्करण्येन शान्ताय दुःखमाजामराय नमः श्रियेन भास्करेण विलोलयेन रारोहाय नमः हस्तेन इन्द्राय नमः दारंगाय नमः धन्येन यममानन्दधान्यकर्त्यै नमः చెప్పండి ఒక్క నిమిషం ఆగుతారు మళ్ళీ అభిషేకం అవుతుంది అభిషేకం చేసుకుంటున్నానండి ఒక్క నిమిషం నేను చేస్తాను नरधानिकर्त्यै नमः सिद्धे नमः सेन सौम्याय नमः शुभप्रदाय नमः बृहस्पताय नमः नन्दाय नमः वरलक्ष्म्यै नमः सुप्रदाय नमः शुभाय नमः हिरण्यप्राकाराय नमः समुद्रतनयाय नमः जयाय नमः मंगलादेव्यै नमः विष्णु अक्षरस्थिताय नमः विष्णुपत्न्यै नमः सन्नाक्ष्यै नमः नारायण समाश्रिताय नमः दारिद्र्यनाशन्यै नमः सर्वभद्रवारिण्यै नमः नवदुर्गाय नमः काले ब्रह्मविष्णुस्वात्मकाय नमः ओम त्रिकालज्ञानसम्पन्नाय नमः भुवनेश्वर्यै नमः ओम महाकाली महालक्ष्मी महासरस्वती स्वप्नदेवता नानाविधा पुष्पाक्षदान् समर्पयामि धूपं वनस्पत्य भवेत्विजय नानागन्धैर्धन्यदाग्रयस्त्रदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाङ्ग्रापयामि दीपं दर्शयामि धूपदीपानन्तरं शुद्धाचमनिजं समर्पयामि नैवेद्यं प्रसादं కూడా अचोदयादत्यन्तर्त्वेनवसिञ्चामस्तमूर्तोऽवस्थनमसि भवान् शङ्करस्वामिनः नमः कदलीफलितनारकलिफलितमृतो भारनैवेद्यमहर्पयामि समानः स्वाहा मध्ये मध्ये पानीयं समर्पयामि उत्तरापोहनं समर्पयामि हस्तो प्रक्षालयामि पादो प्रक्षालयामि आचमनीयं समर्पयामि नाय नमः ताम्बूलं समर्पयामि घोरेभ्यैति मङ्गलनीराजनम् ఇదే మూత పెట్టి దీపం పెట్టుకుందామని చూస్తున్నా కాలుతున్నట్టు మొత్తం వేడా మొత్తం వేడి పని చేయాలి మనసు ఒప్పదు చేసే పని ఏదో పూర్తిగా చేయాలి హిరణ్యవా చిన్నగా ఎట్లా ఇవ్వండి గాలి ఉన్న తగిలితే కష్టం హిరణ్యపాత్రం పూర్ణం దధాతి మధువ్యోధానీతి కథా బ్రహ్మణోపహరతే కథే వేదమాన ఆయుస్తేజో దధాతి భవాన్ శంకరస్వామినే నమః కర్పూర ఆనందమంగళ నీరాయనం దర్శయామి నీరాయనానంద శుద్ధ ఆచమనిజం సమర్పయామి నమస్కరోమి నమః పార్వతీపతే హర హర మహాదేవ మంత్రపుష్పం అక్షింతలు తీసుకున్నాయా ఓం రాజాధిరాజాయ ప్రసఖ్య సాహినే నమో వయం వై శ్రవణాయ కృణ్మహే నమే కామాన్ కామకామాయ మహ్యం కామేశ్వరో వై శ్రవణో దధాతు కుబేరాయ వై శ్రవణాయ మహారాజాయ నమః ఓం తద్బ్రహ్మ ఓం తద్వాయు ఓం తదాత్మా ఓం తత్సత్యం ఓం తత్సర్వం ఓం తత్పురో నమః అంతఃస్థిరతభూతేషు గుహాయాం విశ్వమూర్తిషు త్వం యజ్ఞస్త్వం హతికారస్త్వం ఇంద్రస్త్వం రుద్రస్త్వం విష్ణుస్త్వం బ్రహ్మత్వం ప్రజాపతిః త్వం తదాప ఆపో జ్యోతిరసోమృతం బ్రహ్మ భూర్భువస్సు వరోం సద్యో జాతం ప్రపత్యామి సద్యో జాతాయ వై నమో నమః
భవే భవేనాదిభవే భవస్వ మాం భవోద్భవాయ నమః వామదేవాయ నమో జ్యేష్ఠాయ నమః శ్రేష్ఠాయ నమో రుద్రాయ నమః కాలాయ నమః కలవికరణాయ నమో బలవికరణాయ నమో బలాయ నమో బలప్రమథనాయ నమః సర్వభూతదమనాయ నమో మనోన్మనాయ నమః అఘోరేభ్యో ఘోరేభ్యో ఘోరఘోరదరేభ్యః सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानस्त्रविद्यानामीश्वरस्त्रभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो यो वेदादौ सरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतेनस्ते च परस्य महेश्वरः भगवान् शङ्करस्वामिने नमः दिव्यसुवर्णमन्त्रपुष्पं समर्पयामि आत्मप्रदक्षिणनमस्कारान् समर्पयामि चित्रमाश्चादयामि तामरं मेदयामि वाद्यं घोषयामि नृत्यं दर्शयामि अश्वानारोहयामि गदानारोहयामि समस्त शक्त्योपचार भक्त्योपचार राजोपचार पूजान् समर्पयामि यस्य स्मृत्याश्रामोक्त्यपपूजा क्रियादिषु नूनं सम्पूर्णधान्या सब्जवन्दे नमश्चितमन्त्रहीनं क्रियाहीनं मुक्तिहीनं परमेश्वर यत्पूजमया देव परिपूर्णमुदस्तिनया ध्यानावाहनादिसोरसोपचारपूजाचौषणैवेद्येन भगवान् सर्वात्मकः सर्वं श्री भगवान् शङ्करस्वामी देवता शरणारविन्दार्पणमस्तु पर्याप्त्या अनन्तरायाय सर्वस्तोमोदिरात्र उत्तममहद्भवति सर्वस्याप्त्यै सर्वस्त्यजित्यै सर्वमेव तेनाप्नोति सर्वं जयति देवाः अनन्तभोगोऽस्तु देव्याः अनन्तभोगोऽस्तु सर्वे जनाः सुखिनो भवन्तु लोकास्तमस्ताः सुखिनो भवन्तु यो वैतां ब्रह्मणो वेदामृतेनावृताम्बुरीं तस्मै ब्रह्म च ब्रह्मा च आयुः कीर्तिं व्रजां ददुः भागधेयैनैवैनं दृणयते ब्राह्मण आरुषेय वृद्धरेतो ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरते यावदैर्वै देवतास्तास्तर्वा वेदविधि ब्राह्मणे वसन्ते तस्मात् ब्राह्मणेभ्यो वेदविद्भ्यो दिवे दिवे नमस्कुर्यान्नाश्लीलं कीर्तयेदेता एव देवताः प्रीणाति पर्याप्त्या अनन्तरायाय सर्वस्तोमोदिरात्र उत्तम महद्भवति सर्वस्याप्त्यै सर्वस्यजित्यै सर्वमेव तेनाप्नोति सर्वं जयते शतमानं भवति शतायुः प्रतिष्ठतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते यजमानस्य आयुर्वर्चः यशोबलाभिवृद्धिरस्तु भगवान् शङ्करस्वामी देवता सम्पूर्ण अनुग्रहकराक्षवलहिद्धिरस्सत्यास्तन्तु यजमानस्य कामाः शोभनस्तोममानः कल्याणः తీర్థం గంట ఇవ్వండి గంట ఇస్తే గంటతో ఇస్తాను ఇక గరిటతోటే ఇస్తానన్న తీర్థం ఎందుకంటే ఇది రాగిది కదా కొంచెం మీకే కాలమృత్యహరణం సర్వవ్యాధినివారణం నమస్తే తీసుకెళ్ళండి ఇవన్నీ ప్రసాదాలే అవన్నీ మీరు తీసేసుకోండి నేను తీసుకుపోయి తీసుకోండి మొత్తం ఇంట్లో కూడా ఎవరు తినరు ఇక్కడ ఎవరికైనా ఇచ్చేయాలంటే నేనైనా మళ్ళీ పొద్దున మళ్ళీ గుళ్ళో కొట్టుకు వచ్చేవాళ్ళని తప్ప మళ్ళీ మోసుకురావడం నేను మీరే ఇక్కడ ఎవరికైనా వచ్చే ఉపాయం సాయిబాబు వాళ్ళు ఇచ్చే ఉపాయం నేను కొంచెం ఇచ్చేస్తారు అలా పెట్టండి ఆనక ఎవరికొకటి వచ్చి మీరు అన్నందుకు చెప్పి తీసుకెళ్తాను ఒక అరటి తీసుకెళ్ళండి అదే విషయం 2 గంటలు పట్టండి గట్టిగానే